ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसे जायतामास्मिन् राष्ट्रे राजन्य इषव्यः शूरो महारथो जायता दग्धे धनुर्वोढानड्वानाशुः सप्तिः पुरन्धर्योषा जिष्णुरथेष्ठाः सभेयो स्य यजमानस्य वीरो जायतान्निकामे निकामे नः पर्जन्यो वर्षतु पलिन्यो न ओषधयः पच्यन्तां योगक्षेमो नः कल्पताम्। हरिः ओम्। सर्वे उपविशन्तु इति प्रार्थयामि। इदानीं लौकिकीं प्रार्थनां कर्तुं मेधा रुक्मिणी जयमङ्गला चेति इमाः बालिकाः समाहूयन्ते। स्वागतं कृष्णा स्वागतं कृष्णा शरणागतं कृष्णा स्वागतं कृष्णा शरणागतं कृष्णा इह स्वागतं कृष्णा शरणागतं कृष्णा मधुरापुरी सदना मृदुवदना मधुसूदना इह स्वागतं कृष्णा शरणागतं कृष्णा मधुरापुरी सदना मृदुवदना मधुसूदना इह स्वागतं कृष्णा शरणागतं कृष्णा मधुरापुरी सदना मृदुवदना मधुसूदना इह स्वागतं कृष्णा शरणागतं कृष्णा भोगदाप्तसुलभा सुपुष्पगन्धकलभा भोगदाप्तसुलभा सुपुष्पगन्धकलभा कस्तूरितिलकमहिपा मम कान्तनन्द गोपगन्ध स्वागतं कृष्णा शरणागतं कृष्णा मधुरापुरी सदना मृदुवदना मधुसूदना इह स्वागतं कृष्णा मुष्टिकासूरचाणूरमल्ल विशारद मधुसूदना मुष्टिकासूरचाणूरमल्ल विशारद कुवलया पीडमर्दन कलिङ्गनर्दन गोकुलरक्षण सकल सुलक्षण देव शिष्टजनपाल संकल्प कल्प कल्प शतकोटि असमपराभव धीर मुनि जन विहार मदन सुकुमार दैत्य संहार देव दीना मुनि जन विहार मदन सुकुमार दैत्य संहार देव मधुर मधुर रति साहस साहस रज युवती जनमानस पूजित स्वागतं कृष्णा शरणागतं कृष्णा मधुरापुरी सदना मृदुवदना मधुसूदना इह स्वागतं कृष्णा श्री गुरुभ्यो नमः।
आध्यक्ष्यं स्वीकृत्य अस्मान् अनुग्रहीतुं परमश्रद्धेयाः शमदमान्विताः सकलशास्त्रपारङ्गताः श्रीचरणाः अङ्गीकारं कृतवन्तः सन्ति। तेषां स्वागतं व्याहर्तुं प्राचार्यवर्याः सम्प्रार्थ्यन्ते। श्री गुरुभ्यो नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। आगतेभ्यः श्रीचरणेभ्यः मम प्राथमिक नमस्कारान् निवेद्य किञ्चिदिव स्वागतवचांसि प्रकटयितुम् उत्सहे। वयं सर्वेपि जानीमः, अस्माकं मद्रपुरी संस्कृतमहाविद्यालये प्रायः प्रतिमासम् एतत् सदः प्रचाल्यते। अभिनवविद्यातीर्थ स्वातिविद्वत्सभा इति सभायाः नाम शृङ्गेरी श्रीचरणानां भूतपूर्वाणां नाम्नि आरब्धम् इदं सदः। तत्र महान् कश्चन निधिः निक्षिप्तः, तदाधारीकृत्य प्रतिमासं प्रचाल्यते। अस्याः सभायाः स्वरूपम् एवम् अस्ति, प्रतिसभं कोऽपि महान् विद्वान् सभायाः आध्यक्ष्यं स्वीकृत्य सभां सः प्रचालयेत् इति एतावत् पर्यन्तं। तत्र ये स्वागतीकृताः प्रथमविद्वांसः तेषां मुख्यवाक्यार्थप्रस्तावः विचारः वाक्यार्थविचारः प्रथमं भविष्यति। तदनु अस्माकम् अध्यापकानां मध्ये कस्यचित् अध्यापकस्य यथावकाशं वाक्यार्थवितरणं भवति, वाक्यार्थप्रस्तावः भवति। तदनन्तरं विशिष्य छात्राणां वाक्यार्थप्रस्तावः इत्येवं रीत्या बहोः कालात् प्रायः 7 वर्षेभ्यः अथवा 8 वर्षेभ्यः अयं कार्यक्रमः प्रचलति। इदानीम् अस्माकं सौभाग्यवशात् अत्र आगताः सन्ति अस्माकं तत्र व्यासराजतीर्थमठाधीशाः पूज्य श्रीचरणाः आगताः। तेषां स्वागतम् अस्माकम् अस्य च सदसः अस्याः सभायाः प्रधान आयोजकाः सन्ति अस्माकं महाविद्यालयस्य न्यायविभाग अध्यापकाः डाक्टर् वासुदेवन् महोदयाः। तैः आहूताः कृपया ते झटिति स्वीकृतवन्तः श्रीचरणाः। अतः तादृशस्वीकृतिं प्रति झटिति स्वीकृतवन्तः इति स्वीकृतिं प्रति अस्माकं नमस्कारपूर्वक धन्यवादान् व्याहरामः। तत्र अस्य सदसः इदं वैशिष्ट्यं यत् एतादृशानाम् इतः पूर्वमपि कदाचित् 2 वारम् अथवा 3 वारम् उत्तराधीशस्वामिनाम् आध्यक्षम् आसीत्, कदाचित् पेदावरस्वामिनाम् आध्यक्षम् आसीत्। एवञ्च अस्याः सभायाः एतद् वैशिष्ट्यं विद्यते, न केवलं विदुषाम् अपि तु महतां तत्र आध्यक्ष्यं स्वीकृतवती इयं सभा इति तादृशवैशिष्ट्यं विद्यते। तद्रीत्या आगतेभ्यः तत्र शमदमादिसम्पन्नेभ्यः एतेभ्यः श्रीचरणेभ्यः स्वागतं निवेदयामि। तत्र प्रथमम् अध्यापकानां तत्र समयाभावात् अस्माकम् अध्यापकासु ये वरिष्ठाः सन्ति डाक्टर् मणिद्राविड महोदयाः, तैः वाक्यार्थप्रस्तुतिः भविष्यति। तदनन्तरं तावत् छात्रेषु अन्यतमेन वाक्यार्थप्रस्तावः भविष्यति। एवं कार्यक्रमः अनन्तरं श्रीचरणानाम् अनुग्रहभाषणं भविष्यति इति एवं सङ्कल्पितम् अस्ति। यतः उत्तरत्र कार्यस्य यथा वा अवरोधः न स्यात् तथा अस्माभिः एवं सङ्कल्पितं विद्यते। अतः पुनः पुनः एतेषां स्वागतं निवेदयामि। अन्येभ्यः अपि अध्यापकेभ्यः, छात्रेभ्यः, इतरेभ्यः अतिथिभ्यः तत्र मठात् ये आगताः सन्ति विद्वांसः तेभ्यश्च विद्वद्भ्यः सर्वेभ्यः स्वागतं निवेदयामि। इदानीम् एका सूक्तिः विद्यते, यज्ञोपवीतवहनं न खलु प्रसिद्ध्यै इति एका सूक्तिः। इत्युक्ते यः विप्रः इति अत्यन्तं प्रसिद्धः तस्य यज्ञोपवीतं धृत्वा एव स्वस्य विप्रत्वं साधनीयम् इति निर्बन्धः नास्ति। यज्ञोपवीतवहनं न खलु प्रसिद्ध्यै इति सूक्तेः स्वरूपम् अन्यथा अपि स्यात्। एवं मम अध्यापकैः असकृत् उच्यते स्म श्रीवत्साङ्गाचार्यवर्यैः। तद्वत् द्रविडभाषायाम् अन्यदेकम् आभाणकं विद्यते, ஊரறிந்த பாப்பானுக்கு பூணல் ஒரு கேடா इति एकम् आभाणकं।
यः प्रसिद्धः तस्य यज्ञोपवीतस्य आवश्यकता नास्ति इति द्रविडभाषायां वदति, प्रसिद्ध्यै नास्ति इति वदति इदं संस्कृतसूक्तिः। परन्तु किमर्थं वदामि इत्युक्ते एते आचार्याः अत्यन्तं प्रसिद्धाः, एतान् अधिकृत्य वक्तव्यस्य आवश्यकता नास्ति, प्रसिद्ध्यर्थं वक्तव्यस्य आवश्यकता नास्ति, तथापि सभामर्यादाम् आलोच्य एतान् अधिकृत्य यथामति यथा मया ज्ञातं सर्वं किमर्थम् इत्युक्ते एतेषां प्रशंसार्थं प्रस्तुत्यर्थं तथा न, तत्र यथा वा अत्र आगताः सर्वेपि जानीयुः छात्राः अन्ये च, तदर्थमेव मया उच्यते। तत्र एतेषां जन्मस्थानं बेङ्गलूरु इत्येव श्रुतं। तत्र केचन अत्यन्तं प्रसिद्धाः वैदिकाः आसन्, तेषां कूसन्नार्याचार्याः इति तेषां नाम। तद्वत् पद्मावती इति तयोः दम्पत्योः ज्येष्ठपुत्रत्वेन पूर्वाश्रमकथामहं वदामि, जाताः एते महान्तः। एतेषां पूर्वाश्रमनाम तावत् प्रह्लादाचार्याः इति पूर्वाश्रमनाम। तत्र बेङ्गलूरु मध्ये पूर्णप्रज्ञविद्यापीठम् इति इदानीम् अत्यन्तं सुप्रसिद्धम् आदर्शमहाविद्यालयेषु अन्यतमं विद्यते। तत्र ये पेदावर्स्वामिनः अत्यन्तं प्रसिद्धाः, तेषां शिष्याः आसन्। तेषां शिष्यत्वे एतैः बहुशास्त्राणि अधीतानि, मुख्यतया न्यायशास्त्रं तद्वत् द्वैतवेदान्तशास्त्रम् इति एतदुभयं मुख्यतया अधीतं विद्यते। तत्र एतेषाम् एवं प्रसिद्धिः, तत्र व्यासत्रयम् इति केचन त्रयः ग्रन्थाः प्रसिद्धाः। तेषु व्यासतीर्थाचार्यैः प्रणीतग्रन्थाः, तेषु एते सर्वत्र निष्णाताः एव, तथापि तत्र अत्यन्तं निष्णाताः इति तथा प्रसिद्धिः एतेषां। तदनुरोधेन उत्तरकाले तस्यैव मठस्य एते अधीशाः जाताः इति तावत् किञ्चित् साङ्गत्यं विद्यते तत्र। तदनन्तरं तावत् प्राचीनपद्धत्या एतत् सर्वम् अधीत्य छात्राणां विषये छात्राणां ज्ञानार्थमेव अहं वदामि, ये तावत् प्राचीनपद्धत्या अधीतवन्तः तेषामपि नवीनपद्धति शिक्षाक्रमस्य अन्ततः स्पर्शः अपेक्ष्यते। एते तावत् MA अपि परिसमाप्य तदनन्तरं तत्र यूनिवर्सिटी आफ् बेङ्गलूरु इति विद्यते, तत्र प्राध्यापकत्वं स्वीकृतवन्तः। तत्र संस्कृतविभागस्य HOD रूपेण एते आसन्। तदनन्तरं तत्र अस्माकम् इदानीं नेशनल् संस्कृतविश्वविद्यालयः इति, प्राचीने तावत् केन्द्रीयविद्यापीठम् इति तस्य नाम, तत्र एते कुलपतयः आसन्। मम सौभाग्यम् एवम् आसीत्, यदा एते कुलपतयः आसन् तदानीं प्रायः 2003 इति स्यात् इति अहं चिन्तये। तदानीं तत्र रेफ्रेशर् कोर्स् कृते अहं तत्र गतवान्। तत्र 21 दिनपर्यन्तं मया तद्वत् श्रीकान्तमहोदयैः तत्रैव स्थितं। तत्र प्रतिदिनम् एतेषां दर्शनसौभाग्यम् आसीत्। आवयोः द्वयोः अपि अत्यन्तं शान्ताः इत्युक्ते तादृशशान्तिः कस्यापि भवेद्वा विदुषः इति संशयः एव, तथा शान्ताः। एतेषां कार्यकाले तावत् बहवः कार्यक्रमाः, 21 दिनेषु बहवः कार्यक्रमाः अस्माभिः तत्र अनुभूताः। एतेषां तस्मिन् काले एव द्वैतविभागः तत्र विशेषेण आरब्धः, पोषितः, इदानीमपि विलसति सः विभागः। तत्र तेषु दिनेषु बहवः महान्तः पण्डिताः आगताः, एते अपि तत्र सभार्थम् आगतवन्तः, अस्माकमपि तत्र अन्वयः आसीत्। तत्र अहं स्मरामि, कश्चन प्रसिद्धः आङ्ग्लेयः वैयाकरणः कश्चन आगतः, सः एतेषां काले सः एवं समर्थः इति तदानीं मया श्रुतं। तत्र पङ्क्तिलेखनसमये एव स्वरं तत्र निर्देष्टुं सः शक्नोति इति तादृशसामर्थ्यं तस्य वैयाकरणस्य इति श्रुतं। तदा आगताः। तदनन्तरं प्रोफेसर् चक्रवर्ती इति कोऽपि नैयायिकः, नूतन आङ्ग्लभाषायामपि, ते अपि एतैः आहूताः। तदानीं तेषां सम्माननादिकं कृतं। प्रायः 3 4 वा एतादृशम् अधिवेशनं तस्मिन् समये आसीत्। तदानीं कोऽपि तत्र क्रियामधिकृत्य, व्यापारमधिकृत्य अस्माकं शास्त्रेषु तत्र निष्कृष्य निर्णयः नास्ति इतिवत् कश्चन अवदत् तस्मिन् समये। तत्र तेषाम् आनुकूल्यार्थम् एतैः एकं सूक्तम् उक्तं स्मरामि अहं। तत्र किं कर्म किम् अकर्मेति कवयोऽप्यत्र मोहिताः इति तत् वाक्यम् एते निर्दिष्टवन्तः। तेन तथा उक्तं। तथा तदनन्तरम् अस्माकं महाविद्यालये यदि वदामः, तत्र 2002 इति चिन्तये,
यदा अस्माकं डाक्टर् महामहोपाध्यायः आर् के महोदयः अत्र प्रथमं प्राचार्याः आसन् तेषां काले यदा प्रथमसंवत्सरोत्सवः आनिवर्सरि आसीत् तदानीम् एते आहूताः एते अत्र आगत्य अस्माकं सर्वेषामपि आशीर्वचनानि दत्तवन्तः तदानीं तावत् मीमांसाशास्त्रस्य मीमांसायाः मुख्य तत्र किं कीदृशवैशिष्ट्यं विद्यते तच्च शास्त्रम् अस्माभिरेव पालनीयं पोषणीयं कुत्रापि नास्ति विशिष्य अस्माकं मद्रपुरी संस्कृतमहाविद्यालये अस्ति तत्तावत् अवश्यं पोषणीयम् इति तत्र उपदेशं कृतवन्तः आशंसां कृतवन्तः तदानीमेव मणिद्राविड आचार्याः अपि तत्र आगताः तेषां नाम निर्दिश्य तेषाम् अत्यन्तं पोषणं कर्तव्यं शास्त्रं तावत् मीमांसाशास्त्रं वर्धनीयम् इति तादृश आशीर्वचांसि दत्तानि तदहं स्मरामि अत्रैव आसीत् पुरतः एव सा सभा आसीत् एकवारं तदनन्तरं मया ज्ञातम् अत्र KSRI कृते निरीक्षणार्थम् एकवारम् आगताः इति तदनन्तरं 2006 इति चिन्तये अथवा 7 इति तयोः वर्षयोः अस्माकं महाविद्यालयस्य सेञ्चुरी सेलिब्रेशन् आसीत् तदानीं विशिष्टसभा काचन आसीत् तदानीम् अहम् इदानीं स्मरामि तत्र समासविषये समासशक्तिविषये इति चिन्तये न्यायशास्त्रम् आधारीकृत्य तत्र एतैः वाक्यार्थप्रस्तुतिः तत्र महामहोपाध्याय डाक्टर् कृष्णमूर्तिशास्त्रिवर्यैः एव आहूताः एवम् एते अत्यन्तं प्रसिद्धाः एते तत्र पेदावरस्वामिनाम् अन्यदपि अहम् इदानीम् एते यदा कुलपतयः आसन् तदानीं तावत् कदाचित् पेदावरस्वामिनः आगताः पेदावरस्वामिनाम् उभयोः अपि पार्श्वयोः एते उपविष्टाः यथा विश्वामित्रस्य समीपे रामलक्ष्मणौ तद्वत् एते एकत्र अन्यत्र ಅವರು IAS ಆಫೀಸರ್ ಯಾರು ಸರ್ ಇಲ್ಲ ಪ್ರಸಿದ್ಧ ते एव तत्र अन्ये सर तत्र दिल्ली मध्ये आसन् ते अत्र न सर भवतां काले 2003 मध्ये अत्यन्तं IAS सदृश तत् केडर् मध्ये आसन् किल पञ्चमुखी आचार्य ते एकत्र उपविष्टाः अन्यत्र एते आचार्याः तदानीं तत् चित्रं तत् दृश्यम् इदानीमपि अहं स्मरामि तथा स्वस्य गुरोः समीपे अत्यन्तं विनीताः प्रतिदिनं सायङ्काले यदि पश्यामः स्वस्य कुलपति प्रकोष्ठात् स्व आवासं प्रति तत्र पद्भ्यामेव इदानीं वयं पश्यामः कार्येन यानेनैव सर्वेपि गच्छन्ति यद्यपि स्थलं संक्षिप्तं विद्यते तथापि परन्तु एते प्रतिदिनं तथा एव गच्छन्ति स्म तादृश सरलाः किञ्च सर्वे जानन्ति तत्र वाक्यार्थ विचार प्रस्तुति समये तावत् सर्वं श्रुत्वा तत्र कोपादिकं विना सर्वं श्रुत्वा सावधानेन वक्तुम् एते इतरेषां मतमपि सावधानेन श्रोतुं स्वीकर्तुमपि ते शक्नुवन्ति इति तादृश क्षमापूर्णाः एते आचार्याः एतेषां तावत् बहुभिः विश्वविद्यालयैः सम्माननं कृतं मया श्रुतं 5 विश्वविद्यालयैः एतेषां सम्माननं कृतं लाल् बहदूर् तद्वत् तिरुपति काशी इत्यादि एतैः सम्माननं कृतं विश्वविद्यालयैः तद्वत् महामहोपाध्याय इत्यादि बहु बिरुदभूषिताः एते किञ्च PhD कृते तावत् बहूनां छात्राणां मार्गदर्शनं एतत् सर्वं तावत् पूर्वाश्रमकथा अस्माभिः ज्ञेयं कीदृशवैशिष्ट्यविशिष्टाः महान्तः अत्र अस्मान् अनुगृहीतुम् आगताः इति तदर्थम् अहं वदामि बहूनां मार्गदर्शनं कृतम् एतैः अनेकछात्राणां मार्गदर्शनं कृतं निवृत्त्यनन्तरमपि स्वस्य पाठने सदा रताः एव न तु विरताः मया श्रुतम् अत्र कृष्णा इति अत्र आसीत् KSRI मध्ये सः बहुवारम् एतान् अधिकृत्य बहुवारम् उक्तवान् सः तदानीं श्रीरङ्गपट्टणम् इति कस्मिंश्चित् यत्र गुरुकुलं तत्र यथा वा इतरेषां बहूनां प्रवेशः न स्यात् तादृशस्थले बहूनां व्यग्रतया शास्त्रशिक्षणं कृतम् एतैः इति श्रुतं तथा शास्त्र अध्यापने अत्यन्तं निरताः तदनन्तरं 2002 इति चिन्तये तदानीं राष्ट्रपति पुरस्कृताः 2017 मध्ये एते सन्यासाश्रमं स्वीकृत्य ततः परमपि तस्य व्यासराय
पीठस्य मठस्य तावत् अत्यन्तं परिपोषणम् इत्युक्ते तत्र वैदिकाः भवेयुः शास्त्रज्ञाः भवेयुः तेषां मध्ये शास्त्रस्य वेदस्य वेदसम्प्रदायस्य वा प्रसारणम् इति एकः विषयः परन्तु एतदतिरिच्य लौकिकाः यदि अस्मिन् विषये श्रद्धाळवः भवेयुः तदानीमेव एतयोः द्वयोः अपि विभागयोः पोषणं भविष्यति यदि ते किमपि न जानीयुः न पोषयन्ति तर्हि एतत् सर्वं म्लानमेव भविष्यति अतः एते मयापि श्रुतं तत्र गतवर्षे अथवा ततः पूर्वतनवर्षे तत्र पादयात्रा बेङ्गलूर् मध्ये तावत् महती पादयात्रा सर्वेषामपि लौकिकानाम् उत्साहवर्धनाय तादृशपादयात्रा कार्यक्रमः एतैः स्वयमेव एते तावत् स्वयमेव गतवन्तः पद्भ्यां गतवन्तः इति श्रुतं तादृशवैशिष्ट्यविशिष्टाः अतः पुनः पुनः नमस्कारपूर्वकम् एतेषां स्वागतं सुस्वागतम् इति व्याहरामि अन्येभ्यः अपि स्वागतं व्याहरामि यथासमयं भवन्तः इमां सभां चालयन्तु इति सप्रणामं प्रार्थयामि नमांसि तदनु माला फलवस्त्रादि समर्पणेन सर्वेषां पक्षतः श्रीचरणानां नमस्कारं कुर्वन्तु इति प्रणन्तुं प्राचार्यवर्याः गुरुचरणाश्च सम्प्रार्थ्यन्ते। वाक्यार्थविचारे एव आरम्भणीयः अस्ति अस्माभिः सह स्थातुं श्रीचरणानां कियान् कालः वर्तते इति न ज्ञायते यथा तेषाम् अभिप्रायमनुसृत्य वाक्यार्थविचारो भवतु इति। श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। परमपूज्यानां श्रीचरणानां चरणारविन्दयोः साष्टाङ्गप्रणामान् समर्प्य कञ्चिदेकं विषयम् अधिकृत्य यथाकालं यथामति उपस्थापयामि। न्यायमतानुसारेण चतुर्विंशतिसङ्ख्याकेषु गुणेषु गुरुत्वं एकः गुणः अस्ति। गुरुत्वं यद्भवति तद् अतीन्द्रियं प्रत्यक्षयोग्यं न भवति, अनुमेयं भवति। सामान्यगुणेषु परिगणितः अयं गुणः, कारणगुणपूर्वकेषु गुणेषु च अयं परिगणितः अस्ति। कारणगुणपूर्वकः इत्युक्ते अवयवगुरुत्वेन अवयविनः गुरुत्वम् आरभ्यते इति स्थितिः। इदं गुरुत्वं पतन असमवायिकारणतया सिद्ध्यति। यतः अतीन्द्रियं प्रत्यक्षेण न ज्ञातुं शक्यते, अतः अनुमानेनैव साधनीयं गुरुत्वं।
तच्च पतन आद्यपतन असमवायिकारणतया सिद्ध्यति इति एतत् सर्वं सर्वेषां परिचितं वर्तते। एतदुपरि कश्चन विचारः एवम् आरभ्यते। आरम्भवादो नाम यत्र समवायिकारणात् कार्यं भिन्नम् इति स्वीक्रियते तस्मिन् वादे समवायिकारणगतं गुरुत्वं कार्ये अवयविनि कार्ये गुरुत्वान्तरम् आरभते चेत् तदानीं कश्चन आक्षेपः एवं प्रसिद्धः आक्षेपः वर्तते। मृद्भारात् घटभाराच्च गुरुत्वं द्विगुणं भवेत् इति। इदम् आरम्भवाददूषणार्थम् एतादृश आक्षेपः कृतः अस्ति। सत्यम्, इदानीं तन्तूनामपि गुरुत्वं वर्तते। बहूनां तन्तूनां परस्परसंयोगेन यः पटः अवयवी आरभ्यते तस्मिन् पटे गुरुत्वान्तरम् उत्पन्नं चेत् तन्तवस्तु गुरुत्ववन्तः प्राक् सन्त्येव पटोपि एकः गुरुत्ववान् अधिकः आगतः तदानीं तुलायां तोलने क्रियमाणे गुरुत्व आधिक्यं न अनुभूयते, परन्तु आधिक्येन भाव्यम् आपत्तिः एवं क्रियते। अस्य आक्षेपस्य समाधानं तार्किकप्रक्रियानुसारेण किं कृतमस्ति इति किञ्चित् आलोच्यते। अनेकधा समाधानं प्राचीनग्रन्थेषु उपलभ्यते। नवीनग्रन्थेपि किं समाधानमस्ति एतत् मया अत्र निरूपयितुम् इष्यते। प्राचीनग्रन्थेषु न्यायलीलावत्यादिषु एवं दृश्यते। अवयवे यद्गुरुत्वमस्ति तद्गुरुत्वापेक्षया अधिकं गुरुत्वम् अवयविनि आरभ्यते वा, अवयवेषु विद्यमानगुरुत्वसमानमेव गुरुत्वम् आरभ्यते वा, अथवा न्यूनम् आरभ्यते वा इति अनेके विकल्पाः सन्ति। परिमाणविषये वयं कथं पश्यामः, अवयवपरिमाणापेक्षया अवयविनः परिमाणम् अधिकं भवति। तेन अवयवगतपरिमाणस्य स्वसजातीय स्वोत्कृष्टपरिमाण आरम्भकत्वम् इति दृश्यते। तत्तु दृश्यते, प्रत्यक्षम् इति कृत्वा तत् स्वीकर्तुं शक्यते। तद्वत् अवयविगुरुत्वेन यत् गुरुत्वान्तरम् अवयवगुरुत्वेन यत् अवयविनि गुरुत्वान्तरम् उत्पद्यते तत् अवयवगुरुत्वापेक्षया उत्कृष्टम् इति तु प्रत्यक्षप्रमाणेन न द्रष्टुं शक्यते। अस्यां स्थितौ कारणगुणोत्पन्नेषु गुणेषु गुरुत्वस्य परिगणनं प्राचीनग्रन्थेषु वर्तते, मुक्तावल्यामपि अस्ति। अतः अवयविनि गुरुत्वान्तरम् उत्पद्यते इति तु अपलपितुं न शक्यते, अवश्यम् उत्पद्यते। परन्तु तद्गुरुत्वम् अवयवगतगुरुत्वसमानजातीयम् इत्युक्ते तदपि किञ्चित् वक्तव्यं, किं साजात्यं वैजात्यम् इति। गुरुत्वे किञ्चित् वैलक्षण्यं कार्यवैलक्षण्येन अनुमातुं शक्यते। 1 किलो परिमितस्य वस्तुनः तुलायां तोलने क्रियमाणे यथा यावता वेगेन अधः गच्छति तदपेक्षया अधिकगुरुत्ववतः तत्र स्थापने इतोपि वेगेन पतनं भवति इत्यादि पतने किञ्चित् वैलक्षण्यम् अनुभूयते कार्ये। पतने यद् वैलक्षण्यम् अनुभूयते कार्ये तत् कारणे गुरुत्वेपि वैलक्षण्यं कल्पयति इति स्वीकर्तुं शक्यते। तथा च 1 किलो परिमित
द्रव्यस्य यद्गुरुत्वं किलोद्वयपरिमितस्य च यद्गुरुत्वं तयोर्गुरुत्वयोः अस्ति वैलक्षण्यं किमपि गुरुत्वत्व अवान्तरजातिः इति वा भवतु अन्यविधो वा उत्कर्षो भवतु कश्चन उत्कर्षस्तु तत्र अवगम्यते इत्यत्र सन्देहो नास्ति। सम्प्रति यत्र कपालद्वयेन एकः घटः उत्पन्नः अस्ति तत्र कपालद्वयस्य प्रत्येकम् 1 किलो गुरुत्वम् इति स्वीकुर्मः। तदानीं घटस्य कियत् गुरुत्वं स्यात् कपालद्वयेन आरब्धम् इति कृत्वा गुरुत्वद्वयं मिलित्वा अवयवगुरुत्वद्वयं मिलित्वा अवयविनि किलोद्वयपरिमितं गुरुत्वं तादृशं गुरुत्वम् आरभेत। तथा चेत् इदानीं यदा अस्य घटस्य तोलनं भवति तुलायां तदा घटस्य गुरुत्वं पृथगस्ति किलोद्वयपरिमितं तद् अवयवयोः कपालयोः प्रागेव एकमेकं किलो परिमितं गुरुत्वं वर्तते। आहत्य किलो चतुष्टयम् इतोपि अधिकं स्यात् यतः अवयवगुरुत्वानाम् अनेकेषां तत्र यदा परिगणनं क्रियते आधिक्यमेव स्यात्। परन्तु तदवयवानमिति अत एव अधिकमेव स्यादिति गणयितुं न शक्यते तथा स्यात्। यदि एवं कदाचित् चिन्त्यते यथा सुरभ्यसुरभि अवयवारब्ध घटे गन्धो नाङ्गीक्रियते कः गन्धः उत्पद्येत इत्यत्र विनिगमकं नास्ति इति कृत्वा परस्परप्रतिबन्धात् गन्धशून्यः एव सः घटः उत्पद्यते। अत एव जातिघटितं लक्षणं क्रियते अव्याप्तिवारणार्थं। प्रतीयमानः गन्धस्तु अवयवयोर्गन्धः एव तत्र प्रतीयते इति वदन्ति। तद्वत् घटे गुरुत्वं नैव उत्पद्यते अवयवगुरुत्वमेव तत्र तोलने क्रियमाणे प्रतिभाति इति स्वीकुर्मश्चेत् तदानीम् आक्षेपस्य परिहारो जायते परन्तु अन्यः दोषः आपतति। विरोधस्थले इति तु समीचीनं न निरूपयितुं शक्यते इति अन्यत् तावदेव न अवयविनि गुरुत्वस्य अनभ्युपगमे पतनादि कार्यानुपपत्तिप्रसङ्गः अपि अस्ति। अतः गुरुत्वकार्यम् अस्माकम् अपेक्षितमस्ति। एवं स्वीक्रियते चेत् अन्ततो गत्वा परमाणुष्वेव गुरुत्वं वर्तते इति भविष्यति। तत्र निरूपयितुमेव न शक्यते। अवयविगुरुत्वं यदि निराक्रियते तर्हि परमाणुष्वेव गुरुत्वम् अस्ति इति स्यात्। तर्हि परमाणु कस्मिन्नपि अवयविनि गुरुत्वं नास्ति इति कृत्वा अस्माकं व्यवहारलोपः एव स्यात् तोलनादिव्यवहारलोपः। अतः अवयविनि गुरुत्वम् अवयवगुरुत्वैः अवश्यम् आरम्भणीयम् इति तु स्थितं। यदा आरभ्यते तदा गुरुत्वाधिक्यं कुतो न प्रतीयते इति। आरम्भवादे एव तदानीं परमाणुद्वयात् जणकमुत्पन्नं जणकत्रयात् त्रणकम् इत्येवं क्रमः वर्तते। एवं योऽयं यद् गुरुत्वं परमाणुषु वर्तते तदेव गुरुत्वं जणके विद्यमानमेव गुरुत्वं तणुके एवं रीत्या अल्पमेव गुरुत्वम् अवयविनि महति अवयविनि स्यात्। अत्रापि अयं दोषो भवति खलु। असत्यं तत्रापि क्लेशः एव यदा अत्यल्पमेव गुरुत्वं स्यात् एवं। परन्तु अस्य विषये किञ्चित् समाधानं वक्तुं शक्यते। अस्माभिः यदा तोलनं क्रियते तोलनावसरे एकस्य अवयविनः यद् गुरुत्वं
तदेव अस्माकं व्यवहारपथे आगच्छति इति न। यदा तण्डुलादिकं तुलायां ध्रियते तदा किञ्चित् अधिकतण्डुलाः प्रक्षिप्यन्ते चेत् तदानीं तुलायाः एका कोटिः अधः गच्छत्येव। तत्र अवयविगुरुत्वे कोऽपि भेदः नास्ति, किन्तु संयुक्तपदार्थाः यावन्तः तुलाकोटौ आरोप्यन्ते तावतां गुरुत्वसमूहाधिक्यं वक्तुं शक्यते। गुरुत्वं तु प्रत्येकपर्यवसितः गुणः। इदानीं तण्डुलानां आधिक्यं जातं, संख्यया आधिक्यं जातमिति कृत्वा कस्मिंश्चिदपि एकस्मिन् तण्डुले गुरुत्वाधिक्यं तु न जातं, परन्तु गुरुत्ववतां तण्डुलानाम् आधिक्यात् तद्गुरुत्वमपि तुलायाः अधोगमनं प्रति कारणं भवति इति ज्ञायते। एवं स्थिते यदि अवयविनी गुरुत्वं नारभ्यते इति स्वीकुर्मः, परमाणुगुरुत्वेनैव सर्वो व्यवहारः। तत्र तुलायां तण्डुलकणाः निक्षिप्यन्ते। तण्डुलकणाः बहवः सन्ति, बहुसङ्ख्याकाः सन्ति। प्रत्येकं तस्मिन् कणे गुरुत्वं वर्तते खलु। तानि गुरुत्वानि सम्भूय अस्माभिः अनुभूयते कार्यं कुर्वन्ति इत्यभिप्रायः। परन्तु अत्र एते कणाः न नूतनं वस्तु निर्मान्ति, न एवं तथैव तत्र वस्त्वन्तरं नास्ति। अत्र तु वस्त्वन्तरम् उत्पद्यते। अवयवस्थले वस्त्वन्तरम् उत्पद्यते। अवयवस्थले वस्त्वन्तरम् उत्पद्यते। अतः अत्र बहुभिः मिलितैः तैः अथवा तद्गत गुरुत्वैः गुरुत्वान्तरम् उत्पन्नमिति वक्तुं न शक्यते। एतयोर्मध्ये किञ्चित् वैलक्षण्यमस्ति इति अवश्यं वैलक्षण्यमस्ति। भिन्नभिन्नद्रव्यगतानि गुरुत्वानि मिलित्वा अधिकं कार्यं पतनाधिक्यम् उत्पादयन्ति तस्मिन् स्थले। अत्र तु अवयवी एकः अवयवेषु अनेकेषु समवेतः गुरुत्ववान् भूत्वा तादृशं कार्यम् उत्पादयेत् इति आपादनं वर्तते। अधिकं कार्यम् उत्पादयेत् इति। अस्मिन् विषये एवं न्यायलीलावतीकारैः समाधानं दीयते। कारणगुणपूर्वकत्वं तु गुरुत्वस्य अवश्यम् अङ्गीकार्यं, यतः अवयविनः पतनादिकार्यम् अन्यथा न सम्भवेत्। परन्तु उत्पद्यमानं यद् गुरुत्वम् अवयविनि गुरुत्वं तत् अत्यल्पम् अस्ति चेदपि पर्याप्तं भवति। यतः परिमाणवत् स्वोत्कृष्टपरिमाणजनकत्वनियमस्तु अत्र नास्ति। अवयवगुरुत्वैः अवयविनि गुरुत्वम् उत्पादनीयं, तद्गुरुत्वम् अत्यल्पम् इति कृत्वा अत्यल्पगुरुत्वाधिक्येन कार्यविशेषः नास्माभिरनुभूयते। तत्र तैः उदाहरणमिदं दीयते। तुलायां यदा भारवद्द्रव्यं समतया स्थापितमस्ति तदा मक्षिकादिकम् आगत्य एकस्मिन् पार्श्वे उपविशति चेत् किञ्चित् भाराधिक्यं तु इदानीं जातमेव, परन्तु तुलाकोटेः अधोगमनं नास्ति। मक्षिकायाः तत्र उपरि उपवेशनेन भाराधिक्यं जातमिति तु अवश्यं स्वीकार्यं। मक्षिकायाः अपि अस्ति, गुरुत्वमस्ति। अतः अवयवगुरुत्वैः अवयविनी उत्पद्यमानं गुरुत्वम् अतिस्वल्पं वर्तते इति कृत्वा तद्वशात् अवयविनी उत्पन्ने सति तस्य यदा तोलनं क्रियते तदा किञ्चित् गुरुत्वाधिक्यं भवति चेदपि विशिष्य तत्कार्यं नोपलभ्यते इति। गुरुत्वान्तरमेव, अत्रापि गुरुत्वान्तरमेव खलु, द्विगुणत्वं न भवति इति अहं वदामि। यतः अवयवेषु विद्यमानं गुरुत्वमपि ईदृशमेव। यावन्तः परमाणवः सन्ति तद्गुरुत्वानि मेलयित्वा
तदनन्तरं तदवयवी इति रीत्या अन्तिमावयविपर्यन्तं गन्तव्यं। बहूनां गुरुत्वानां समुदायः अत्र तिष्ठति। तत्र किञ्चिदेव आधिक्यं घटरूप गतगुरुत्वस्य जातम् इति कृत्वा तावता महद्वैलक्षण्यं कार्ये नानुभूयते इति एकः पक्षः उक्तः। एतदपेक्षया गुरुत्वरूपो गुणः अवयविनि गुरुत्वान्तरारम्भको न इति कल्पने तर्हि क्लेशः अस्ति खलु? पूर्वमेव तदेव उक्तं, अवयविनि गुरुत्वकार्यं न स्यात्। यः घनीभूतपदार्थः इत्युच्यते तत्र परमाणुबाहुल्यं वर्तते, परमाणूनां भूयसा पुञ्जवादे तथैव तद्विषयेपि विचारः अस्ति। तत्र सामग्र्यां सत्यां कार्योत्पादः अवश्यं भवेत्। अवश्यं भवेत्। अत्र च तत्र अवयवद्वयनिष्ठ गुरुत्वद्वयं तावत् कारणं वर्तते, अन्यत् किमपि प्रतिबन्धकं नास्ति। तस्य सत्यां सामग्र्यां तत्र अधिकं किञ्चित् गुरुत्वं भवेदेव, नोत्पद्यते इति वक्तुं न शक्यते इति अवश्यम् उत्पद्यते। एवञ्च किं जातं, गुरुत्वं द्विगुणं भवेदिति आक्षेपस्य तु इदं समाधानं लब्धं। मृद्भारात् घटभाराच्च गुरुत्वं द्विगुणं भवेत् इति यः आक्षेपः कृतः, द्विगुणं गुरुत्वं न भवेत्। यतः अवयवानां मिलित्वा यावदस्ति गुरुत्वं तावदेव गुरुत्वं यदि अवयविनि उत्पद्येत तदानीमेव द्विगुणत्वं स्यात्। तथा नास्ति, किञ्चिदाधिक्यं वर्तते, तेन महत् तत् अत्यल्पम् इति स्वीकुर्मः। एतत् सर्वं न निरूपयितुं शक्यते, यतः इदं तु अतीन्द्रियं किल, प्रत्यक्षेण न निरूपयितुं शक्यते, कार्यवशात् कल्पयामः एवं भवति इति। कैश्चित् इदम् उच्यते, गुरुत्वं अवयवेषु यावद्वर्तते तत् समानमेव गुरुत्वम् अवयविनि अपि उत्पद्यते इति। समानम् उत्पद्यते इत्युक्ते इदानीं किं स्वीकर्तव्यं, कपालयोः यावद्गुरुत्वमस्ति तावदेव गुरुत्वं घटे उत्पद्यते इति खलु वक्तव्यं। तदा द्वैगुण्यस्य वारणं कथं भवति इत्युक्ते तेषाम् अयमाशयः, कपालयोर्यद्गुरुत्वमस्ति तद्गुरुत्वं कियत् इति तदवयवयोः गुरुत्वेन अस्माभिः चिन्तनीयमस्ति। अन्ततो गत्वा अन्तिमेषु अवयवेषु परमाणुषु यद्गुरुत्वमस्ति तदपेक्षया अधिकगुरुत्वम् इति किमपि नास्त्येव। एवञ्च परमाणुगतगुरुत्वसमानं गुरुत्वमेव परमाणुभ्याम् आरब्धे द्व्यणुके, द्व्यणुकैरारब्धे त्रिणुके, ततः परम् आरब्धेषु अवयविषु सर्वत्र तादृशमेव गुरुत्वमस्ति। तावदेव गुरुत्वमस्ति। यावन्तः परमाणवः वर्तन्ते तावतां परमाणूनां यावन्ति गुरुत्वानि तेषां यः समुदायः तदपेक्षया इदानीं द्वणुकेषु वा अन्तिम अवयविपर्यन्तं वा अधिकं गुरुत्वम् आगतम् इति तु नास्ति, समानं गुरुत्वं तु वर्तते। समानं गुरुत्वम् इत्यपि परमाणुगतगुरुत्वसमानगुरुत्वमेव इदं सर्वम्। समानगुरुत्वम् इत्यङ्गीकारेपि तत्र अवयवगतं गुरुत्वम् अन्यदेव, तत्समानं गुरुत्वं च अवयविनि अन्यदेव। एवञ्च गुरुत्वद्वयं तत्र जातं, गुरुत्वद्वयसमावेशे तु अधिकमेव स्यात्। जातं मम विवक्षितं किम् इति निरूपयामि। इदानीं केवलम् एवं स्वीकुर्मः, परमाणुगुरुत्वम् इत्येव गुरुत्वमस्ति, तदपेक्षया अधिकं न्यूनं वा किमपि गुरुत्वं नास्ति। इदानीं द्व्यणुकं यदा उत्पन्नं तदा द्व्यणुके परमाणुगुरुत्वसमानं गुरुत्वम् उत्पन्नमस्ति। एकमेव गुरुत्वम् उत्पद्यते द्व्यणुके, एकस्मिन् द्रव्ये गुरुत्वद्वयं भवितुं नार्हति, अतः एकं गुरुत्वम्। इदानीं परमाणुत्रयस्य यावत् गुरुत्वं भवेत् मिलितस्य तावत् द्व्यणुके गुरुत्वं स्यात्। यथा परमाणुद्वयं तु प्रागेव अस्ति, द्व्यणुकं तु इदानीम् आरब्धं, तस्यापि परमाणुतुल्यमेव गुरुत्वं वर्तते, अतः एकस्य परमाणोः यावदधिकं भवति तावदधिकं जातं। त्रिभिः द्व्यणुकैः यदा त्र्यणुकम् आरब्धं तदा त्रयाणां द्व्यणुकानां परमाणुतुल्यमेव गुरुत्वं वर्तते, तत् त्रयाणां त्र्यणुके तु परमाणुतुल्यमेव गुरुत्वम् एकम् आरब्धमस्ति। आहत्य एकस्य परमाणोः योजने सति यावत् गुरुत्वम् अधिकं स्यात् तावदेव त्रिणुकोत्पत्तौ गुरुत्वाधिक्यं जातं। तर्हि अनया रीत्या महति घटेपि
परमाणुतुल्यमेव गुरुत्वं तद् अवयवैः आरब्धमिति कृत्वा तत्र यावन्तः परमाणवः गुरुत्ववन्तः अवयवाः सन्ति तावत्सु एकस्य परमाणुगुरुत्वस्य आधिक्यं जातम् इति कृत्वा महद्वैलक्षण्यं कार्ये नैव दृश्यते इति अन्ये वदन्ति। परन्तु एतद्द्वयमपि तथा स्वरसं न भवति इति चिन्तयामः। कथं स्वरसं न भवति इत्युक्ते परिमाणस्य गुरुत्वस्य च किञ्चित् वैलक्षण्यं गुरुत्वेपि अवान्तरवैजात्यमपि स्वीकर्तव्यम् इति अस्ति। तत् कथम् इत्युक्ते स्थूलपिण्डः यः अस्ति, स्थूलपिण्डः अतीव सम्मर्दं कृत्वा अल्पाकारः क्रियते चेदपि सुवर्णपिण्डस्य यादृशं गुरुत्वं तादृशं गुरुत्वं तत्र नैव भवति। एवञ्च यदि परमाणुगुरुत्वमेव अवयविगुरुत्वं स्यात् नाम तत्तुल्यमेव गुरुत्वं स्यात् चेत् स्थूलपिण्डस्य सुवर्णपिण्डस्य च किं वशात् गौरवं वर्तते, भारवैलक्षण्यं कुतः? अतः अवयविनि यद् गुरुत्वमस्ति तत्र परमाणुगुरुत्वापेक्षया अस्ति किञ्चिद् वैलक्षण्यम् इति स्वीकर्तव्यमेव। तत् गुरुत्वत्वव्याप्य जातयः स्वीक्रियन्तां यद्वशात् सुवर्णपिण्डं भवति चेत् तस्य भाराधिक्यम् अनुभूयते, स्थूलपिण्डस्य तु न अनुभूयते। एवं स्थितिः अस्ति। अतः सपक्षः गतः। अत्यल्पं गुरुत्वम् अधिकम् आगच्छति इति यः पक्षः सोऽपि अनयैव रीत्या गतः। कुतः इत्युक्ते एकस्य कपालस्य अपरस्य कपालस्य च गुरुत्वद्वयं यदा मिश्रितं भवति तदा तोलने क्रियमाणे द्वैगुण्यम् अस्माभिः अनुभूयते तुलायां धारणे सति। तस्मात् इदमेकम् अस्माभिर्दृश्यते, गुरुत्वाश्रयभूतानां द्रव्याणां या संख्या वर्तते तावत् गुरुत्वमेलनं यदा भवति तदा द्विगुणं त्रिगुणं चतुर्गुणम् एवं रीत्या गुरुत्वाधिक्यं भवति। तद्वशात् कार्यमपि भवति, कार्यवैजात्यमपि अस्ति। अतः कथं परिहर्तव्यम् इत्युक्ते एवमस्ति। तुलायाः कोटिद्वयं यदा किमपि वस्तु न स्थापयामः तदानीं वयं पश्यामश्चेत् समानं भवति, न अधः गच्छति नापि उपरि गच्छति इति स्थितिः। गुरुत्वं तत्र समं वर्तते, उभयोः कोट्योः समं वर्तते चेत् इतः परम् एकस्यां कोटौ वयं किमपि निक्षिपामश्चेत् तदा अधः गच्छति। इदानीम् अस्याः कोटेः अधोगमनं प्रति प्राक् स्थितं गुरुत्वं कारणमिति न, यत् आगतं द्रव्यं तदीयं गुरुत्वमेव कारणम् इति वक्तव्यं। तदीयं गुरुत्वं यदा कारणं स्वीक्रियते तदा इतोपि एकम् अपरं द्रव्यं स्थाप्यते चेत् इतोपि शीघ्रम् अधः पतनं भवति। तदा किं ज्ञायते? एकं द्रव्यं स्थाप्यते चेत् यावत् कार्यं भवति तदपेक्षया द्रव्यद्वयं स्थाप्यते चेत् तदा कार्यवैलक्षण्यं भवति। एतच्च मया किमर्थं प्रदर्श्यते? अन्वयव्यतिरेकाभ्याम् इदमस्माभिर्ज्ञातुं शक्यते। केवलम् अवयविगतम् एकमेव गुरुत्वं कार्यमारभते इति न, अनेकेषां द्रव्याणां गुरुत्वानि मिलित्वापि एकं कार्यम् आरभन्ते इति तुलाकोटेः अवनमनस्थले इदं दृश्यते। एवं स्थिते सुगमतया अस्माभिः इदम् अवगन्तुं शक्यते। अवयविना यावता गुरुत्ववता भाव्यं तावद् गुरुत्वम् अस्माभिः अवयविनः एव गुरुत्वं परिशील्यते। तावद् गुरुत्वं तेन कथं सम्पादितं? तस्य कारणं तद् अवयवगतगुरुत्वम् इति वक्तव्यम्। अवयविस्थले एकैकम् अवयवं परिशीलयामश्चेत् निश्चयेन तावद् गुरुत्वं कस्यापि अवयवस्य नास्त्येव। अन्ततः परमाणुपर्यन्तं गम्यते चेत् तावद् गुरुत्वं नास्त्येव कस्यापि। अतः अनेक अवयवगतगुरुत्वानि मिलित्वा
गुरुत्ववद्द्रव्यद्वयं मिलित्वा यावत् कार्यं कर्तुं शक्नोति तदपेक्षितं गुरुत्वं यद्भवति तावद् गुरुत्वम् अवयविनि आरभते इति स्वीकर्तव्यमेव। एवं स्वीक्रियमाणे पूर्वापेक्षया द्विगुणं गुरुत्वम् इदानीं जातमेव। तदपि अस्माभिः न वारयितुं शक्यते। मृद्भारात् घटभाराच्च गुरुत्वं द्विगुणं भवेत् इति यदस्ति तत् इष्टापत्या समाधेयं। क्षणं कार्यप्रतिबन्धः इति न कथयामि किमिति। यतः द्विगुणगुरुत्वं कार्ये वर्तते इति तु अस्माकं प्रत्यक्षविरोधाय न भवति, यतः गुरुत्वस्य अतीन्द्रियत्वात्, किन्तु कार्यवैलक्षण्याय भवेत् इति चिन्तनीयमस्ति। इदानीं कार्यवैलक्षण्ये कीदृशं गुरुत्वं कारणम् इति पश्यामः। कोटिद्वयमपि यदा समानं वर्तते, एकस्मिन् पार्श्वे एकः कपालः स्थापितश्चेत् अधः गच्छति, पुनः कपालद्वयं स्थापितं चेत् इतोपि विलक्षणं कार्यं जायते। इदं गुरुत्वद्वयं यदस्ति तत्र तुलाकोटेः अधोगमनं प्रति किं गुरुत्वं कारणम् इत्युक्ते अस्माभिरेवं वक्तव्यं, गुरुत्वविशिष्टगुरुत्वं कारणम् इति। गुरुत्ववैशिष्ट्यं गुरुत्वे कथम् इत्युक्ते स्वसमवायिसंयुक्तसमवेतत्वादिसम्बन्धेन गुरुत्वविशिष्टगुरुत्वस्य कारणत्वं स्वीकर्तव्यमस्ति। यदा द्रव्यद्वयम् एकस्मिन् तुलायाः पार्श्वे स्थापयामः, एकस्य द्रव्यस्य गुरुत्वं स्वपदेन स्वीक्रियतां, स्वसमवायि तद्द्रव्यं, तत्संयुक्ता तत्तुलाकोटिः, तत्संयुक्तम् अपरं द्रव्यं, तत्समवेतत्वं गुरुत्वे वर्तते। तर्हि स्वसमवायिसंयुक्तसमवेतत्वम् अनेन सम्बन्धेन गुरुत्ववैशिष्ट्यं गुरुत्वान्तरे जातं। तर्हि गुरुत्वविशिष्टगुरुत्वस्य विशिष्टकार्यजनकत्वम् अस्ति। एवं यावन्ति द्रव्याणि स्थापयामः तत्र सर्वत्रापि स्वसमवायिसंयुक्त इति वा वर्धते। संयोग एव तत्र घटनीयः परम्परासम्बन्धे, न समवायः। प्रथममन्ते च समवेतत्वं, यतः गुरुत्वं तु कार्यवैलक्षण्ये सम्पादकं। तर्हि प्रकृते किं जातं, सः सम्बन्धः नास्ति। कथं नास्ति? कपालद्वयं वर्तते, तयोर्मेलनेन नूतनः अवयवी घटः उत्पन्नः। घटः तुलायाम् एकस्यां कोटौ आरोपितः अस्ति। इदानीं द्वैगुण्येन कार्यभाराः कथं जातः इत्युक्ते एककपालगतगुरुत्वं स्वीकर्तव्यं। तादृशकपालगतगुरुत्ववैशिष्ट्यं द्वितीयकपालगतगुरुत्वे तु भवितुमर्हति। स्वसमवायिसंयुक्तसमवेतत्वम् इति अनेन सम्बन्धेन गुरुत्ववैशिष्ट्यमस्ति। परन्तु अवयवावयविनोः संयोग अनङ्गीकारात् स्वसमवायिसंयुक्तसमवेतत्वसम्बन्धेन अवयवगुरुत्ववैशिष्ट्यम् अवयविगुरुत्वे नागच्छति, नास्ति। एवञ्च तादृशपतनादिकार्यस्य हेतुभूतं यद् गुरुत्वविशिष्टगुरुत्वं तन्नास्ति इति कृत्वा पतनादिकार्यापत्तिर्नास्ति। एवञ्च प्रत्यक्षविरोधस्तु कोऽपि नास्ति। स्वकीयसिद्धान्तं संरक्ष्य पुनः तत्र आक्षेपः यः परपक्षतः आगतः तस्य समाधानमपि तार्किकरीत्या एवं वक्तुं शक्नुमः इति। अयञ्च विषयः गुणनिरूपणे रामरुद्र्याम् अस्माकं मातामहपादैः विवेचितः अस्ति। सः मया दृष्टः। तर्हि अयं विषयः कश्चन नूतनः स्यात् इति चिन्तयित्वा विदुषां पुरतः उपस्थापितः। एवं यद्यपि तार्किकरीत्या इदं समाधानं सम्यक् रोचते, तत्र आत्मविशेषगुणानां स्वोत्तरवृत्तिगुणनाश्यत्वम् अङ्गीक्रियते। एवञ्च प्रकृतेपि गुरुत्वविषयेपि
अयं न्यायः अस्माभिः अङ्गीकरणीयः स्यात्। अवयवद्वयगुरुत्वाभ्यां यदा गुरुत्वान्तरम् उत्पन्नं तन्नाश्यत्वं तावत् अवयवगुरुत्वयोः अङ्गीक्रियताम् अनुभवस्तु कल्पना क्रियते। यतोहि अनुभवः अधिकगुरुत्वस्य अनुभवो नास्ति। पूर्वं यावद् गुरुत्वम् अनुभूतं तावदेव अधिकं नास्ति, अल्पमपि नास्ति। अतः उत्तरसोत्तरवृत्तिगुणनाश्यत्वं एवं नाशाय एव परन्तु तत्र कश्चन क्लेशः स्यादिति अहं चिन्तयामि। यदा अवयवी उत्पन्नः तदा अवयवेषु यदि गुरुत्वं न स्यात् तर्हि अवयवमात्रस्य स्थापनेन तत्र गुरुत्वकार्यं यत् पतनादिकमस्ति तन्न स्यात्। उदाहरणार्थं तुलाकोटो अहं साक्षात् न आरूढः, किन्तु हस्तम् एवं स्थापितवान् अस्मि, तदा तुलाकोटेः अधोगमनं तु दृश्यते। तर्हि सम्पूर्णः अवयवी तत्र न आरोपितः, अवयविनि गुरुत्वोत्पादनेन कृतार्थम् अवयवगुरुत्वं नष्टं भवति इति स्वीकुर्मश्चेत् हस्तमात्रप्रसारणे सति तुलाकोटेः अवनमनं न स्यात्, अधोगमनं न स्यात्। अतः एवं चिन्तनीयम्, अवयविनि गुरुत्वम् अस्त्येव, अवयवेष्वपि गुरुत्वमस्ति। यथा क्रियाविषये उच्यते खलु, अवयविनि क्रिया नास्ति परन्तु अवयवे क्रिया जायते इति, तद्वत् स्वीकर्तव्यं स्यात् इति भाति। श्री गुरुभ्यो नमः। नमस्सभायै साध्यक्षायै। ब्रह्मसूत्रे श्रीकण्ठभाष्ये अपै दीक्षितेन्द्राणां ग्रन्थे शिवार्कमणिदीपिकायां शास्त्रयोनित्वात् इत्यधिकरणे पूर्वपक्षे ईश्वरानुमाने किञ्चित् विचारितमस्ति शिवार्कमणिदीपिकायां, तदिह अनूद्यते। तत्र जगत्कारणत्वेन सिद्धं ब्रह्म शास्त्रैकगम्यम् उत प्रमाणान्तरेणापि गम्यम् इति संशये जगत्कारणं ब्रह्म प्रमाणान्तरेणापि गम्यम् इति पूर्वपक्षः। तत्र पूर्वपक्षे ईश्वरानुमाने किञ्चित् विचारितमस्ति। तत्र आदौ प्रसिद्धं यदनुमानं तदेव अत्र अनुद्यते। क्षित्यङ्कुरादिकं सकर्तृकं कार्यत्वात् घटवत् इति अस्ति। तत्र प्रथमं कार्यत्वेन हेतुना सकर्तृकत्वं साधितं वर्तते। तत्र स्वरूपासिद्धिः आशङ्क्यते। ननु यावता कार्यत्वं पक्षे जगति न साधितं तावता तं हेतुकृत्य सकर्तृकत्वं साधयितुं न शक्यते इति कृत्वा प्रथमं कार्यत्वं साधनीयं। तर्हि अनुमानान्तरेण कार्यत्वं साध्यते। क्षित्यङ्कुरादिकं कार्यं सावयवत्वात् इति। इदानीं सावयवत्वेन हेतुना कार्यत्वं प्रसादितं वर्तते। यत् सावयवत्वेन हेतुना कार्यत्वं प्रसादितं तं हेतुकृत्य इदानीं सकर्तृकत्वं साधयितुं शक्यते इति कृत्वा स्वरूपासिद्धिः वारिता वर्तते इति। इदानीम् अत्र कश्चन विचारः, यदि सावयवत्वेन हेतुना कार्यत्वं साध्यते तर्हि सावयवत्वं किं रूपम् इति तत् निरूपणीयमस्ति। तत्र सावयवत्वं हि अवयवारब्धत्वरूपं स्वीक्रियते। सावयवत्वं नाम अवयवारब्धत्वं सावयवत्वम् इत्यङ्गीक्रियते। इदम् अवयवारब्धत्वरूपं सावयवत्वं द्रव्ये अस्ति इति कारणात् तं हेतुकृत्य कार्यत्वं क्षित्यङ्करादिषु उपपादयितुं शक्यते इति चेत् तत्र यदि अवयवारब्धत्वरूपं सावयवत्वं स्यात् तर्हि गुणादिषु भागासिद्धिः आशङ्क्यते। आदिशब्देन क्रियायाः एवं ध्वंसस्य ग्रहणं क्रियते। गुणे क्रियायां ध्वंसे च यद्यपि कार्यत्वम् अस्ति तथापि उक्तरूपसावयवत्वम् इत्युक्ते अवयवारब्धत्वरूपं सावयवत्वं नास्ति इति कारणात् गुणादिषु इदं भागासिद्धिः आशङ्क्यते। एवं न शक्यते इति। अपि च अवयवारब्धत्वं नाम अवयवजन्यत्वम् एवञ्च क्षित्यङ्कुरादिकं
जन्यम् अवयवजन्यत्वात् इत्युक्तं स्यात् तद्युज्यते वा? कार्यत्वसाधनाय कार्यत्वसाधनाय एवं स्वरूपासिद्धिः आशङ्किता तद्वारणार्थं प्रथमं पक्षे कार्यत्वं साधनीयम् एवम् अवयवारब्धत्वेन हेतुना किं साध्यते? कार्यत्वम् एवं तत्रैव मया यद्मुक्तमस्ति अवयवारब्धत्वं नाम अवयवजन्यत्वात् अतिरिक्तम् अवयवारब्धत्वं नास्ति। एवञ्च इदम् इदं जन्यम् जन्यत्वात् साध्याविशिष्टता दोषः अवयवेति एवं तत्र अवयवजन्यत्वं सिद्धं चेत् जन्यत्वमपि सिद्धं तथा च जन्यत्वे अवयवजन्यत्वेन जन्यत्वसाधने सिद्धसाधनता भवेत्। एवं तत्र विचारः कर्तव्यः। अवयवजन्यत्वम् यदि स्वीक्रियते तर्हि परिष्कारः नापेक्षते। यदि अवयवारब्धत्वरूपं सावयवत्वम् अङ्गीक्रियेत तर्हि एवं गुणादिषु भागासिद्धिः। तर्हि सावयवत्वं नाम किम् इति पुनः प्रश्नस्तिष्ठति। तर्हि इदानीं सावयवत्वं च द्रव्यसमवेतत्वरूपं सावयवत्वम् इदानीं द्रव्यसमवेतत्वरूपं सावयवत्वं स्वीक्रियते। कुतः यदि द्रव्यसमवेतत्वरूपं सावयवत्वम् अङ्गीक्रियेत तत् द्रव्यादित्रिके द्रव्ये गुणे क्रियायां च यद्यपि सम्भवति तथापि ध्वंसमादाय तत्र भागासिद्धिः या पूर्वम् आशङ्किता तस्याः भागासिद्धेः तादवस्थितिम् इदानीम् अस्ति इति कारणात् अपि च ध्वंसमादाय भागासिद्धिः या आशङ्किता तस्याः तादवस्थ्यम् अपि च कार्यत्वाभाववति सामान्ये उक्तरूपस्य सावयवत्वस्य इत्युक्ते द्रव्यसमवेतत्वरूपस्य सावयवत्वस्य कार्यत्वाभाववति सामान्ये विद्यमानत्वात् व्यभिचारः। तस्मात् द्रव्यसमवेतत्वरूपं सावयवत्वं स्वीकर्तुं न शक्यते इदानीमपि सा एव स्थितिः। तर्हि पुनः सावयवत्वं नाम किम् इत्युक्ते अवयवसहितत्वं सावयवत्वम् अवयवत्वं हि स्वरूपसम्बन्धविशेषः इत्येवं स्वीक्रियताम्। इदानीम् अवयवसहितत्वं सावयवत्वम् अवयवत्वं नाम अयमस्य अवयवः इति प्रतीतिसिद्धः स्वरूपसम्बन्धविशेषः अवयवत्वं स्वीक्रियते। एवं स्वीकारे द्रव्ये सम्भवति किल इत्युक्ते यद्यपि द्रव्ये सम्भवति तथापि गुणादिषु न सम्भवति इदम् ईदृशम् सावयवत्वं गुणादिषु न भवति इति कारणात् भागासिद्धिः। अपि च कार्यत्वाभाववति काले नित्यपदार्थे उक्तरूपस्य सावयवत्वस्य विद्यमानत्वात् व्यभिचारः। तथा हि तत्र क्षणः लवः मुहूर्तः इति एते कालस्य अवयवाः इति प्रतीत्या उक्तम् अवयवत्वम् एतेषु त्रिषु वर्तते। तादृश अवयवसहितत्वं काले आगतम् इति कारणात् यदि अवयवसहितत्वं सावयवत्वम् अवयवत्वं हि स्वरूपसम्बन्धविशेषः इति यदि अङ्गीक्रियेत तर्हि कालान्तर्भावेन व्यभिचारः भवति इति कारणात् ईदृशं सावयवत्वमपि स्वीकर्तुं न शक्यते इत्यागतं। तर्हि अवयवत्वं हि स्वरूपसम्बन्धविशेषः इति तथा मास्तु परस्परवियोजनार्हत्वं सावयवत्वं परस्परवियोजनार्हत्वम् अवयवत्वं तादृश अवयवसहितत्वं सावयवत्वम् इति स्वीक्रियताम् इति। परस्परवियोजनार्हत्वं नाम परस्परविश्लेषयोग्यत्वम् इदम् अवयवत्वेन ईदृशम् अवयवत्वं स्वीकृत्य तादृश अवयवसहितत्वं सावयवत्वम् इति अङ्गीक्रियते। तर्हि काले व्यभिचारः वारितो वर्तते इति चेत् तदानीमपि ध्वंसमादाय भागासिद्धिः या आशङ्किता वर्तते तत्र तादृशभागासिद्धेस्तादवस्थ्यमेव अस्ति इति कारणात् ईदृशमपि सावयवत्वं स्वीकर्तुं न शक्यते इति स्थितम्। अवयवत्वं स्वरूपसम्बन्धविशेषः इति कथ्यते चेत् किञ्चिदिव अस्वारस्यम् अनुभूयते। यतोहि सम्बन्धो हि किञ्चित् प्रतियोगिकः किञ्चित् अनियोगिकश्च। सम्बन्धो हि किञ्चित् प्रतियोगिकः किञ्चित् अनियोगिको भवति। न हि स्वरूपसम्बन्धविशेषः इत्यङ्गीकारेपि
सम्बन्धस्य सम्बन्धिनिरूप्यत्वात् तत्र किञ्चित् प्रतियोगिकत्वं किञ्चित् अनयोगिकत्वम् अङ्गीकार्यमेव। स्वरूपसम्बन्धविशेषः इति संज्ञा मात्रं सम्बन्धः इति अभिप्रायेण नास्ति शास्त्रग्रन्थे अखण्डम् इत्यर्थे एवं तत्र तर्हि सम्बन्धपदं त्यज्यतां स्वरूपविशेषः स्वरूपविशेषः इति वक्तव्यम्। इत्यर्थे स्वरूपसम्बन्धविशेषः इति लिखन्ति ग्रन्थेषु। तर्हि स्वरूपविशेषः इति स्वीकृत्य अथवा संज्ञात्वेन स्वीकृत्य स्वरूपसम्बन्धविशेषः इति तथा तर्हि ईदृशम् अवयवत्वं परस्परवियोजनार्हत्वरूपमपि अवयवत्वं न सम्भवति। तादृश अवयवसहितत्वस्य सावयवत्वस्य ध्वंसे अविद्यमानत्वात् इदानीं भागासिद्धेस्तादवस्थ्यमेव इति चेत् तत्र उच्यते। तर्हि अवयवत्वं नाम किम् इति प्रश्ने तत्र भाष्ये एवं पङ्क्तिर्वर्तते। भाष्यकारैः एवम् उक्तं जगदिदं सावयवं कार्यमेव इति उक्तं। तत्र कार्यमेव इति उक्तत्वात् यद्यत् कार्यं तत्सर्वं नियमेन सावयवं भवति इति नियमो नास्ति। अत्र यदि कार्यत्वं तर्हि सावयवत्वेन हेतुना इदम् उपपादयितुं शक्यते। यदि कार्यत्वं तर्हि तत्र सावयवत्वम् अस्ति इति अङ्गीकर्तुं शक्यते इति। सावयवं तत् कार्यं भवति इत्येव व्याप्तिः। एवं यद्यत् कार्यं तत् सावयवम् इति विवक्षा नास्ति। तर्हि यत्र कार्यत्वं सद्दिग्धं तत्र सावयवत्वेन हेतुना कार्यत्वम् उपपादयितुं शक्यते इति तात्पर्यं तत्रैव पर्यवस्यति। इदानीं कुत्र सन्दिग्धम् इत्युक्ते क्षित्यङ्कुरादिषु कार्यत्वम् अस्ति न वा इति तत्रैव संशयः। तर्हि द्रव्ये कार्यत्वम् अस्ति न वा इत्युक्ते अस्ति इति उच्यते। तत् केन हेतुना इत्युक्ते सावयवत्वेन हेतुना इति वक्तव्यं। तत्र सावयवत्वं नाम अवयवसहितत्वम्। अवयवत्वं हि परस्परवियोजनार्हत्वरूपं परस्परविश्लेषयोग्यत्वम् अवयवत्वं। तादृश अवयवसहितत्वस्य सावयवत्वस्य क्षित्यङ्कुरादिषु विद्यमानत्वात् तं हेतुकृत्य कार्यत्वम् उपपादयितुं शक्यते इति कारणात् यदि कार्यत्वं सिद्धं तर्हि तं हेतुकृत्य सकर्तृकत्वम् उपपादयितुं शक्यते। तस्मात् हेतोः स्वरूपासिद्धेः वारणं कर्तुं शक्यते इति। तत्र तदेव कुत्र सन्दिग्धं तत्रैव कार्यत्वं साधनीयम्। इदानीं तु अभावस्थले ध्वंसे न सन्दिग्धम् एवं क्षित्यङ्कुरादिषु अस्ति न वा इति द्रव्यसामान्ये अस्ति न वा इति तत्र चिन्तनीयं। तत्र तु ईदृशं कार्यत्वम् ईदृशेन सावयवत्वेन हेतुना कार्यत्वम् उपपादयितुं शक्यते। अवयवत्वं परस्परवियोजनार्हत्वम् अवयवत्वं परस्परवियोजनार्हत्वं सावयवत्वम् घटद्वयस्य संयोगः अपि भवति, घटद्वयस्य वियोगोऽपि भवति। घटद्वयम् अन्त्यावयवी, अर्थात् किञ्चित् प्रति अवयवत्वं घटद्वये नास्त्येव। तर्हि यदि परस्परविश्लेषयोग्यत्वम् अवयवत्वम् इति उच्यते चेत् घटद्वये अतिव्याप्तिः स्यात्। अतएव किं कृतम् अवयवत्वं इदमेव स्वरूपसम्बन्धविशेषे एव इदमस्य अवयवः इति प्रतीतिसाक्षिकं यत् स्थलं तत्रैव यदवयवत्वं सा प्रतीतिः प्रथमम् अस्ति वा इति परीक्षणीयं। प्रतीतिरस्ति चेत् तत्रत्य अवयवानाम् एवं स्वभावः वर्ण्यते तावदेव। घटद्वयस्य अयं घटः अस्य अवयवः इति प्रतीतिरेव नास्ति। तर्हि अवयवावयविनोः कश्चन सम्बन्धः तत्र कश्चित् विशेषः उक्तः तावदेव। तस्मात् इदानीं स्वरूपासिद्धिः वारिता अस्ति इति उक्तम्। इदानीं तु अनुमानं कथमस्ति क्षित्यङ्कुरादिकं सकर्तृकं कार्यत्वात् घटवत् इति अस्ति। इदानीम् अत्र सिद्धसाधनम् आशङ्क्यते। कथमिति चेत् तत्र विशिष्य वैशेषिकनये सहस्रतन्तुकपटात् एकतन्तुविश्लेषे सति तादृश साधारणैः उत्पन्नस्य पटस्य नाशः पटान्तरस्य उत्पत्तिः इत्येवं तैः अङ्गीक्रियते। पटस्य विनाशः पटान्तरस्य उत्पत्तिः इति अङ्गीक्रियते। तादृशपटान्तरोत्पत्तिं प्रति कर्तृत्वं कस्य सिद्ध्यति इत्युक्ते येन एवम् एकस्य अवयवस्य एवम् इदं पृथक्करणं कृतं वर्तते तस्य एव कर्तृत्वं सिद्धं। तुल्यरीत्या अत्रापि भूखण्डः यः वर्तते तदवयवसाधारणैरुत्पन्नः भूखण्डः तत्र एकस्य अंशस्य पृथक्करणं वा अथवा एकस्य अंशस्य पूरणं वा इदानीं कृतं वर्तते। इदानीं भूखण्डान्तरम् उत्पन्नम् इति। तर्हि तादृशस्य भूखण्डान्तरस्य कर्तृत्वं कस्य सिद्ध्यति इत्युक्ते येन एकस्य अवयवस्य पूरणं येन कृतं वर्तते तस्यैव सिद्ध्यति इति कारणात् अस्मदादिविलक्षणः ईश्वरः तत्र कर्तृत्वेन न सिद्धः इति कारणात् शिशाधैषितार्थसिद्धिं विना पक्षे साध्यपर्यवसानं दृश्यते इति कारणात् अर्थान्तरमपि अत्र आक्षेप्तुं शक्यते अथवा सिद्धसाधनदोषः स्यात्। तर्हि
क्षित्यङ्कुरादिकं सकर्तृकं कार्यत्वात् घटवत् इत्यत्र सिद्धसाधनम् आशङ्क्यते। अनादिना किञ्चित् मृदः विश्लेषे कृते भूखण्डान्तरम् उत्पन्नम् इति भविष्यति। एवं तादृशभूखण्डान्तरस्य कर्तृत्वं कुत्र आगतम् इत्युक्ते येन एवं कृतं वर्तते तस्यैव आगतं, न तु अस्मदादिविलक्षणस्य इति एवम् आगतम् इति कारणात् सिद्धसाधनम् आशङ्क्यते। तत्र सिद्धसाधनस्य परिहारार्थं यदि केवलं क्षितित्वं पक्षतावच्छेदकं तर्हि एवं क्लेशः भवति। आद्यक्षितित्वं पक्षतावच्छेदकं क्रियते। आद्यक्षितित्वम् इति पक्षतावच्छेदकम् अङ्गीक्रियते तर्हि आद्यक्षितेः कर्तृत्वं तु अस्य पुरुषस्य न सम्भवति, येन तावत् एकांशस्य पूरणम् अथवा पृथक्करणं कृतं वर्तते। तादृशस्य पुरुषस्य आद्यक्षितिं प्रति कर्तृत्वं न सम्भवति। अस्मदादिविलक्षणः यः ईश्वरः वर्तते तस्य एवं तर्हि आद्यक्षितित्वम् इति पक्षतावच्छेदकम् अङ्गीक्रियते तर्हि एवं सिद्धसाधनम् आशङ्कितुं न शक्यते इति जातम्। ध्वंस असमानकालीनक्षितित्वम् तर्हि जन्यकृतिजन्यभिन्नत्वम् इति वा वक्तव्यम्। अस्य तु जन्यकृतिजन्यभिन्नत्वम् अङ्गीकर्तव्यम्। येन तावत् एकांशस्य पूरणम् अथवा पृथक्करणं कृतं वर्तते तन्निष्ठा या कृतिः सा च कृतिः जन्यकृतिः भवति इति कारणात् जन्यकृतिजन्यत्वमेव क्षित्याम् आगतं। जन्यकृतिजन्यभिन्नत्वम् इत्युक्ते नित्यकृतिजन्यत्वम् अत्र विवक्षितं चेत् एवं भिन्नत्वं निवेशनीयम्। एवं तथा निवेशिते चेत् इदं सिद्धसाधनं भवितुं न अर्हति इति उक्तम्। इदानीम् अत्र एवं व्याख्याने अनुमानान्तरम् अत्र प्रयुक्तं वर्तते। तत्र अनुमानप्रयोगश्च इत्थं वर्तते इत्युक्ते क्षित्यङ्कुरादि भिन्नत्वं भिन्न त्यक्त्वा अनुमानान्तरं तत्र उच्यते। व्याख्याने एवमस्ति, अनुमानान्तरम् इत्थं वर्तते, स्वोपादानगोचर जन्यकृतिजन्यभिन्नानि समवेतानि जन्यानि इति पक्षः। स्वोपादानगोचर अपरोक्षज्ञानचिकीर्षाकृतिमज्जन्यत्वं साध्यते भावकार्यत्वात् इति हेतुनिर्देशः। पटवत् घटवत् इति उदाहरणं। तत्र क्रमेण पक्षघटकदलानां सार्थक्यं चिन्त्यते। तत्र पक्षनिर्देशः कथमस्ति, स्वोपादानगोचरजन्यकृतिजन्यभिन्नानि समवेतानि जन्यानि इति अस्ति। अत्र जन्यमात्रपक्षीकरणे ध्वंसान्तरभावेन बाधः आशङ्क्यते। तथा हि तत्र यदि केवलं जन्यमात्रं पक्षीक्रियेत तर्हि ध्वंसोऽपि पक्षैकदेशो जातः। तादृशध्वंसे पक्षैकदेशे साध्याभावनिश्चयो जातः। साध्यं किम् इत्युक्ते स्वोपादानगोचर अपरोक्षज्ञानचिकीर्षाकृतिमज्जन्यत्वं साध्यं। तादृश उपादानत्वघटितं यत् साध्यं तद् इदानीं पक्षे नास्ति इति कारणात् साध्याभावनिश्चयः पक्षैकदेशे जातः इति कारणात् तत्र बाधः आशङ्क्यते। ध्वंसस्य ग्रहणे तद् उपादानं किञ्चित् अप्रसिद्धम् इति कारणात् तद्गोचरायं कृतिः इति वक्तुं न शक्यते। तादृशकृतिमज्जन्यत्वाभावः इदानीं साधितो वर्तते इति कारणात् पक्षैकदेशे ध्वंसमादाय तस्मात् बाधः। तद्वारणार्थं किं कर्तव्यम् इत्युक्ते केवलं जन्यमात्रपक्षीकरणे एवं दोषः, समवेतानि जन्यानि इति तथा पक्षनिर्देशः क्रियताम्। समवेतेन समवायसम्बन्धेन जायमानत्वम् इति ध्वंसस्य न भवति इति कारणात् अत्र भक्षात् बहिर्भूतो जातः ध्वंसः। तर्हि इदानीं तु बाधः यः आक्षिप्तः सः इदानीम् एवं वारितो वर्तते इति। एवमपि यदि समवेतानि जन्यानि इति तावन्मात्रपक्षीकरणे सिद्धसाधनम् आशङ्क्यते। इत्युक्ते समवेतजन्यः भवति घटः, तत्र कुलालकर्तृकत्वं पूर्वमेव सिद्धम् इति कारणात् सिद्धसाधनम् आशङ्क्यते। तद्वारणार्थं किं कर्तव्यम् इत्युक्ते पक्षे एकं विशेषणं देयं। तथा हि कृतिजन्यभिन्नत्वं पक्षे विशेषणं देयमिति। तर्हि इदानीं पक्षः कथमस्ति इत्युक्ते समवेतानि जन्यानि इति पक्षः। तत्र पक्षतावच्छेदकं किम् इत्युक्ते कृतिजन्यभिन्नत्वं पक्षतावच्छेदकं कार्यम्।
यदि कृतिजन्यभिन्नत्वं पक्षतावच्छेदकं तर्हि कृतिजन्यत्वमेव घटे अस्ति, कृतिजन्यभिन्नत्वं नास्ति इति कारणात् पक्षात् बहिर्भूतो जातः इति कारणात् यः सिद्धसाधनो दोषः आशङ्कितः सः वार्यते इति उच्यते चेदपि दोषान्तरम् इदानीम् आयाति। यदि कृतिजन्यभिन्नत्वं पक्षतावच्छेदकम् अङ्गीक्रियेत तर्हि पक्षः कथमस्ति, समवेतानि जन्यानि इति पक्षः, पक्षतावच्छेदकं कृतिजन्यभिन्नत्वम् इति। तर्हि जन्यभिन्नत्वं पुनः जन्येन भवति इति कारणात् पक्षतावच्छेदकाभाववत् पक्षो जातः इति कारणात् आश्रयासिद्धिः स्यात्। तर्हि आश्रयासिद्धिवारणार्थं कृतिजन्यभिन्नत्वं पक्षतावच्छेदकं न कर्तव्यं, तत्र कृतौ जन्यत्वं विशेषणं देयं। तर्हि जन्यकृतिजन्यभिन्नानि समवेतानि जन्यानि, जन्यकृतिजन्यभिन्नत्वं पक्षे विशेषणं देयं। केवलं कृतिजन्यभिन्नत्वं पक्षे विशेषणमिति यदि दीयते तदानीमेव आश्रयासिद्धिः आशङ्कितुं शक्यते। यदि कृतौ जन्यत्वं निवेश्यते पुनः विशेषणं तर्हि जन्यकृतिजन्यभिन्नानि समवेतानि जन्यानि इति पक्षनिर्देशः इति पक्षो जातः। इदानीं तु आश्रयासिद्धिः आश्रयासिद्धेः वारणं कृतम् इति। इदानीमपि तत्र सन्दिग्ध अनैकान्तिकता मृदङ्गादिशब्दमादाय आशङ्क्यते, मृदङ्गादिशब्दमादाय सन्दिग्ध अनैकान्तिकता आशङ्क्यते। तत्र पक्षः इदानीं कथमस्ति इत्युक्ते जन्यकृतिजन्यभिन्नानि समवेतानि जन्यानि इति पक्षः। इदानीं पक्षात् बहिर्भूतो जातः कः इत्युक्ते सन्दिग्ध अनैकान्तिकता आशङ्क्यते। सन्दिग्ध अनैकान्तिकता नाम पक्षभिन्ने हेतुमतिसाध्यसंशये सन्दिग्ध अनैकान्तिकता इति उच्यते। इदानीं पक्षात् बहिर्भूतो जातः मृदङ्गादिशब्दः कथमिति चेत् इदानीं पक्षः कथमस्ति, जन्यकृतिजन्यभिन्नानि समवेतानि जन्यानि। मृदङ्गादिशब्दः यः वर्तते सः जन्यकृतिजन्यः एव, न तु जन्यकृतिजन्यभिन्नत्वं तत्र नागतम् इति कारणात् यदि जन्यकृतिजन्यभिन्नत्वं तर्हि पक्षे तस्य निवेशः कर्तुं शक्यते, परन्तु जन्यकृतिजन्यत्वमेव अस्ति। तद् भिन्नत्वाभावात् मृदङ्गादिशब्दः इदानीं पक्षात् बहिर्भूतो जातः। तत्र भावकार्यत्वरूपहेतुर्वर्तते, परन्तु स्वोपादानगोचर अपरोक्षज्ञानचिकीर्षा कृतिमज्जन्यत्वरूपं साध्यं तत्र अस्ति न वा इत्युक्ते ईश्वरीयकृतिमज्जन्यत्वं तत्र अस्ति न वा इति संशयः अस्ति। तर्हि पक्षभिन्ने हेतुमति मृदङ्गादिशब्दे स्वोपादानगोचर अपरोक्षज्ञानचिकीर्षा कृतिमज्जन्यत्वम् अस्ति न वा इति संशयः अस्ति इति कारणात् सन्दिग्ध अनैकान्तिकता आशङ्क्यते। तद्वारणार्थं किं कर्तव्यम् इत्युक्ते तत्र जन्यकृतौ एकं विशेषणं पक्षभिन्ने हेतुमति साध्यसन्देहे निश्चितहेतुमति निश्चितहेतुमति साध्यभिन्ने सन्दिग्धः पक्षे साध्यसन्देहे द्वयमपि अस्ति, सिद्धवन्यदस्ति, सिद्धवन्यदस्ति। साध्यवति हेतुसन्देहे भवति, हेतुमति साध्यसन्देहे भवति, तदपि अस्ति। तर्हि इदानीं पक्षात् बहिर्भूतो जातः इति कारणात् पक्षभिन्नत्वं तत्र सः हेतुमान् अस्ति, तत्र साध्यमस्ति न वा इति संशयो जातः। तद्वारणार्थं किं कर्तव्यम्, इदानीं पक्षः कथमस्ति, जन्यकृतिजन्यभिन्नानि समवेतानि जन्यानि इति अस्ति। तत्र जन्यकृतौ स्वोपादानगोचरत्वं विशेषणं देयं। तर्हि इदानीं पक्षः कथमस्ति, इदानीं पर्यवसितः पक्षः इदमेव भवति, स्वोपादानगोचर जन्यकृतिजन्यभिन्नानि समवेतानि जन्यानि इति पक्षः। इदानीं स्वशब्देन मृदङ्गादिशब्दस्य ग्रहणं कर्तुं न शक्यते। कुतः इत्युक्ते तादृशस्य शब्दस्य यद् उपादानम् आकाशः, तादृश आकाशविषयिणी इयं कृतिर्न भवति इति कारणात् स्वशब्देन घटः स्वीक्रियते। घटस्य मार्दङ्गिकस्य या कृतिः सा कृतिः इदानीं गृहीतुं न तु मृदङ्गावच्छिन्न आकाशगोचरा न भवति, अतीन्द्रियत्वात् न भवति इति कारणात् स्वशब्देन घटस्य उपादानं यत् मृत् तद्गोचरा या जन्यकृतिः कुलालनिष्ठा जन्यकृतिः तादृशजन्यकृतिजन्यभिन्नत्वम् इदानीं मृदङ्गशब्दे आगतम् इति कारणात् इदानीं मृदङ्गशब्दस्यापि पक्षे अन्तर्भावात् मृदङ्गादिशब्दमादाय या सन्दिग्ध अनैकान्तिकता आशङ्किता वर्तते सा इदानीं वारिता वर्तते। तस्मात् पर्यवसितः पक्षः कथमस्ति इत्युक्ते स्वोपादानगोचर जन्यकृतिजन्यभिन्नानि समवेतानि जन्यानि इति पक्षः। तत्र स्वोपादानगोचर अपरोक्षज्ञानचिकीर्षा कृतिमज्जन्यत्वं साध्यते भावकार्यत्वरूपहेतुना इति इदं किञ्चित् अनुमानान्तरं तत्र शिवार्कमणिदीपिकायां प्रदत्तं वर्तते। तद् इदानीम् उक्त्वा इत्युक्त्वा विरम्यते। धन्यवादाः।
विंशतिनिमेषपर्यन्तम् अन्येन अनुवादः भवति न एवं विंशतिनिमेषेषु समाप्यताम् श्रीगुरुभ्यो नमः। श्रीचरणानां चरणारविन्दयोः साष्टाङ्गं प्रणिपत्य उपस्थितान् सर्वांश्च प्रणम्य गुरूंश्च प्रणिपत्य वैशेषिकदर्शने न्यायकन्दल्यनुसार न्यायकन्दली प्रशस्तपादभाष्यानुसारं शब्दस्य नाम अनुमानत्वं व्यवस्थापनाय आं नाम वैशेषिकान् अनुमाने अन्तर्भावः यथा भवति तथा प्रयतते। तत्र इदं तु प्रसिद्धं नाम वैशेषिकानां मते द्विविधमेव प्रमाणं भवति, प्रत्यक्षम् अनुमानञ्च इति। नैयायिकानां तु प्रसिद्धमस्ति प्रत्यक्षम् अनुमानम् उपमानं शब्दः इति चत्वारि प्रमाणानि इति तु प्रसिद्धानि। तत्र उपमानशब्दयोः उक्तेषु एव अन्तर्भावो भवति इति वैशेषिकानाम् आशयः। तत्र वस्तुतः इदं सर्वमतसाधारण्येन साधनीयं, नाम ये शब्दस्य प्रमाणत्वं ये अङ्गीकुर्वन्ति तेषां सर्वेषामपि नाम सर्वेषामपि मतम् आश्रित्य सर्वेषां तत् आश्रित्य अनुमाने अन्तर्भावः वक्तव्यः, परन्तु केवलं नैयायिकमतमात्रम् आश्रित्य उच्यते। इदानीं केवलं नैयायिकं प्रति साधनीयमस्ति तावन्मात्रं, तावदेव। किमर्थं तथा इत्युक्ते कारणद्वयम्। एकं नाम नैयायिकमते वैशेषिकानां मते च आप्तोक्तत्वं शब्दस्य प्रमाणत्वे प्रयोजकं भवति। इदं तु मतद्वयसाधारण्येन वर्तते इति कृत्वा किञ्चित् सौलभ्यं भवति विवरणे तेषां मते निरूपणावसरे। अतः इदमेकं कारणं। किञ्च नैयायिकं प्रति किमर्थं विशिष्य साध्यते इत्युक्ते नैयायिकाः इदानीम् अर्थापत्तेः प्रमाणान्तरत्वं नाङ्गीकुर्वन्ति। नाम तेषाम् एतादृशी रीतिर्वर्तते नैयायिकानां, केवलं किञ्चित् कार्यकारणभावे ईषद्वैलक्षण्यं दृष्ट्वा, नाम अनुपपत्तिप्रतिसन्धानं किञ्चित् तदनुरोधेन किञ्चिद्वैलक्षण्यम् अवगतम् इति तावन्मात्रेण प्रमाणान्तरत्वं यथा अन्यैरङ्गीक्रियते वेदान्तिभिः तद्वत् ते नाङ्गीकुर्वन्ति। यदि क्लुप्तेष्वेव अन्तर्भावः कर्तुं शक्येत तर्हि पृथक्तया तस्य प्रमाणत्वं न स्वीकर्तव्यम् इति या रीतिः अर्थापत्तिप्रमाणनिरूपणावसरे तैः उपयुज्यते, सा रीतिः वैशेषिकैः अत्रापि योज्यते इत्येव। तदेव नाम इदं किञ्चित् केवलं कार्यकारणभावे वैलक्षण्यमात्रेण प्रमाणान्तरत्वं न स्वीकार्यं। तदेव उक्तं यद् अनुपपत्तिप्रतिसन्धानम् इदमेव अन्यैः क्रियते, मीमांसकादिभिः अन्यैः यत् क्रियते तत्तु प्रमाणान्तरेण सम्भवति चेत् प्रमाणान्तरत्वं न स्वीकार्यम् इति या रीतिः अर्थापत्तिप्रमाणविषये सा एव रीतिः वैशेषिकैः अत्रापि योज्यते। आम्, नाम तेषां तु अभिप्रायः केवलं कार्यकारणभावे ईषद्वैलक्षण्यं जातमिति कृत्वा प्रमाणान्तरत्वं स्वीकार्यम् इति तेषां नास्ति। अन्येषां यथा वर्तते तद्वन्नास्ति, तावदेव विशेषः। तर्हि सा रीतिः अत्रापि योज्यते वैशेषिकैः इति एतावन्मात्रं विशेषः। तत्र दीपिकायां तु इदं प्रसिद्धं यत् अनुमानमुक्तं, नाम एतानि पदानि स्मारितार्थसंसर्गवन्ति, नाम तात्पर्यविषयीभूतस्मारितार्थप्रमापूर्वकानि, आकाङ्क्षादिमत्पदकदम्बकत्वात् इत्यनुमानम्, अथवा एते पदार्थाः मितस्संसर्गवन्तः आकाङ्क्षादिमत् पदोपस्थितत्वात् पदोपस्थाप्यत्वादिति वा इदं यद् अनुमानं तस्मिन् विषये न निरूप्यते, नाम तादृशम् अनुमानमादाय न निरूप्यते इदानीं। परन्तु का रीतिः अनुसृता इत्युक्ते शाब्दबोधे या रीतिर्वर्तते नैयायिकानां
तामेव रीतिं स्वीकृत्य सः यः शाब्दबोधः सः अनिमित्यात्मकः इति व्यवस्थापितश्चेत् अभीष्टं सिद्ध्यति इति वैशेषिकानां रीतिः। अनुमानं तु किमर्थम् इत्युक्ते अनुमानं बहुधा खण्डितं न्यायकन्दल्यां, नाम तात्पर्यविषयत्वं किमर्थं निवेशितं, प्रमा इति किमर्थम् उक्तम् इति रीत्या खण्डितम्। अतः अनुमानमादाय तैः न विचारिता। किन्तु यदि शाब्दबोधे या शाब्दबोधरीतिः वर्तते नैयायिकानां, तामेव रीतिं स्वीकृत्य सः यः शाब्दबोधः सः अनिमित्यात्मकः इति उक्तं चेत् अभीष्टं सिद्ध्यति वैशेषिकानाम् इति तामेव रीतिम् उपपादयामि। तत्र शाब्दबोधे चैत्रः ग्रामं गच्छति इत्यत्र ग्रामनिष्ठकर्मतानिरूपक अनेनानुकूल गमनानुकूलकृतिमान् चैत्रः इति बोधः भवति। प्राचीनानां मते चेत् ग्रामनिष्ठसंयोगानुकूलक्रियानुकूलकृतिमान्, नाम द्वितीयार्थः संयोगः, कर्मत्वं संयोगरूपम्, अतः संयोगानुकूलक्रियानुकूलकृतिमान् इति बोधः भवति। तत्र इदानीम् एतादृशः यः विशिष्टः एतादृशः यः विशिष्टः बोधः वर्तते, सः बोधः कस्मात् जातः इत्येतत् किञ्चित् विचारणीयं। नाम शाब्दबोधं प्रति किं किं कारणं भवति इत्युक्ते पदार्थोपस्थितिः, पदजन्या उपस्थितिः, एवं पदयोः भवति आकाङ्क्षा, एवं अर्थयोः योग्यता सन्निधिः। अयं यः कारणसमुदायः, उदाहरणार्थं तदेव उच्यते ग्रामम्, उदाहरणार्थं ग्रामम् इत्यत्र ग्रामपदाकाङ्क्षितं यद् अम्पदम्, एवं ग्रामपदजन्य उपस्थित्यव्यवहित उपस्थितिविषय उपस्थापकं यद् अम्पदम्, एवं ग्रामपदयोग्यं नाम योग्यार्थ उपस्थापकञ्च यत् पदं, नाम सर्वं पदनिष्ठमिति स्वीकृत्य योज्यते। नाम तर्हि ग्रामपदाकाङ्क्षितं यद् अम्पदं, ग्रामपदयोग्यं, ग्रामपदसन्निहितञ्च यद् अम्पदं, नाम अयं यः सः कारणसमुदायः स एव विशिष्टबोधौ कारणम् इति तेषां रीतिः वर्तते। तत्र इदानीं ग्रामम् इत्यत्र ग्रामपद अम्पदयोः या आकाङ्क्षा योग्यता सन्निधिः, अयं यः कारणसमुदायः सः ग्रामनिष्ठकर्मता नाम ग्रामनिष्ठकर्मतानुकूल गमनानुकूलकृतिमान् इति एतादृशं विशिष्टं बोधं जनयितुं पर्याप्ता न भवति, नाम समर्था न भवति। किन्तु ग्रामनिष्ठं कर्मत्वम् इति यः अखण्डः बोधः, तादृशबोधजनकत्वमेव एतेषां सः तस्य कारणसमुदायस्य विद्यते इति वक्तव्यम्। न इदानीं यः विशिष्टः बोधः अस्ति, इदं वस्तुतः नैयायिकैरङ्गीकार्यम् अस्ति, कस्यापि पदस्य एवं यः कारणसमुदायः वर्तते तस्य कारणसमुदायस्य अवान्तरबोधजनकत्वमेव वर्तते, विशिष्टमहावाक्यार्थजनकत्वं नास्ति। महावाक्यार्थजनकत्वम् इदं तु योजयितुं शक्यते केवलं योग्यताज्ञानस्य अस्ति इति, नाम विशिष्टं योग्यताज्ञानम् एकं जायते इति अङ्गीकार्यं। नाम कथमुच्यते इत्युक्ते ग्रामनिष्ठकर्मतानिरूपक गमनानुकूलकृतिमद् इदम् इति कृतिमत् विशिष्टम् इत्याकारकं योग्यताज्ञानम् एकं विशिष्टं स्वीकृत्य तस्माद् विशिष्टः बोधः जायते इति तु वक्तुं शक्यते। तथा किमर्थं स्वीकर्तव्यम् इत्युक्ते अन्यथा वह्निना सिञ्चति इत्यत्र श्रमः भवति। नाम वह्निना सिञ्चति आम्, परन्तु इदानीं तादृशविशिष्टबोधजनकत्वं कस्यापि पदस्य नास्ति, यतः ग्रामम् इत्यत्र ग्रामपद अम्पदयोः या आकाङ्क्षा योग्यता सन्निधिः, नाम यः कारणसमुदायः सः ग्रामनिष्ठं कर्मत्वम् इत्येतादृशं बोधमेव जनयति, न तु ग्रामनिष्ठकर्मतानुरूपकगमनानुकूलकृतिमान् इति बोधम्। एवमेव अम्पदधात्वर्थयोः यदस्ति स एव कारणसमुदायः, सोऽपि तद्विशिष्ट नाम कर्मत्वनिरूपकं गमनम् इति अवान्तरबोधं जनयितुमेव समर्थः भवति सः कारणसमुदायः, न तु विशिष्टं बोधं जनयति। तथा च किं जातम् इत्युक्ते कस्यापि पदस्य तादृशविशिष्टबोधजनकत्वं नास्ति इति तु नैयायिकैः स्वीकार्यं। समुदाय नास्ति खलु, तदा आकाङ्क्षादिकं नास्ति खलु, अत एव उच्यते केवलं योग्यताज्ञानस्य वक्तुं शक्यते, केवलं विशिष्ट तदेव। इदानीं समुदायादिकं नास्ति खलु, यदा योग्यताज्ञानं वा ग्रामपद अम्पदयोर्योग्यताज्ञानं तदा नास्ति, यदा अन्तिमपदश्रवणकाले
अतः एकं वक्तुं शक्यते विशिष्टयोग्यताज्ञानम् एकं कल्पयित्वा विशिष्टयोग्यताज्ञानात् विशिष्टशाब्दबोधः भवति। केवलं विशिष्टयोग्यताज्ञानस्यैव तादृशशाब्दबोधजनकता वक्तुं शक्यते, न तु अन्येषां। पदज्ञानस्य वाक्यार्थबोधं प्रति करणत्वं नैयायिकैरङ्गीकार्यं खलु। तदेव अवान्तरबोधं प्रत्येव चरितार्थं भवति। अतः कार्यजनकत्वन्नाम तत्र कार्यशब्देन महावाक्यार्थबोधः न स्वीकार्यः, किन्तु अवान्तरबोध एव। तथा च ग्रामम् इत्यत्र ग्रामपदाकाङ्क्षितं यद् अम्पदं, ग्रामपदयोग्यं, ग्रामपदसन्निहितं, सर्वं पदनिष्ठम् इति स्वीकृत्य उच्यते। ग्रामपदयोग्यं, ग्रामपदसन्निहितं च यद् अम्पदं तत् ग्रामनिष्ठं कर्मत्वम् इत्येतादृशबोधे एव चरितार्थं भवति इति कृत्वा कार्यशब्देन अयम् अवान्तरबोधः एव स्वीकार्यः। इदानीम् एतावदेव, नाम सः यः अवान्तरबोधः वर्तते सः बोधः अनुमित्यात्मकः इति निरूपितं चेत् स्वीकुर्मश्चेत् कः क्लेशः? प्रयोजकता तेषामेव पदानां प्रयोजकता भवतु, पर्यवसितबोधं प्रत्यपि सा वा न स्वीकर्तव्या न। इदानीम् आकाङ्क्षा वा योग्यता ज्ञानं वा तदा नास्ति खलु, तदुपपादनी खलु। योग्यताभिः न यदा पदानि न पदद्वयं मिलित्वा तदेव। इदानीं पदद्वययोः या योग्यता नाम पदद्वयस्य योग्यता या वर्तते सा तु योग्यताज्ञानं तु तदा अन्तिमपदश्रवणकाले नास्ति। अत एव मया इदमुक्तं, यः कारणसमुदायः सः ग्रामनिष्ठं कर्मत्वम् इति बोधजनने एव चरितार्थं भवति। परन्तु एवं सर्वत्र स्वीकारे किं स्यात् इत्युक्ते वह्निना सिञ्चति इति वाक्यमपि प्रमाणं स्यात्। यतोहि तत्रापि वह्निना इत्यत्र तृतीया मध्ये मया न श्रुतं किञ्चित्, परन्तु एवं जानामि तत् योग्यताज्ञानं हि शाब्दबोधं प्रति कारणं स्वीक्रियते। आम्। एवञ्च शाब्दबोधात् प्राक् किञ्चित् ज्ञानम् अपेक्षितं नैयायिकानां कृते। तथैव तत्र इमानि पदानि तत्र स्मारितार्थसंसर्गज्ञानपूर्वकाणि इत्यत्र योग्यताज्ञानस्थाने इदं ज्ञानं निवेश्यते। एवं रीत्या तयोः साम्यं वर्तते, तत्र किञ्चित् किमपि वैलक्षण्यं तावन्नास्ति इति अभिप्रायः इति मन्ये। परन्तु नैयायिकानां सिद्धान्तस्तु अयोग्यतानिश्चयप्रतिबन्धकः। योग्यताज्ञानस्य कारणत्वं नाङ्गीकुर्मः। परन्तु इदानीं कुत्र किञ्चित् पुनः उपपादयामि। इदानीं ग्रामं चैत्रः ग्रामं गच्छति इत्यत्र ग्रामनिष्ठ संयोगानुकूलक्रियानुकूलकृतिमान् इति बोधः भवति। अयं यः बोधः विशिष्टः बोधः सः कस्मात् जातः, तत्र कारणं किम् इत्येतद् विचारणीयं। तत्र कारणं किं भवति इत्युक्ते ग्रामम् इत्यत्र पदजन्या उपस्थितिः कारणं। नाम नैयायिकानां कारणत्वेन किं किं स्वीक्रियते इत्युक्ते पदजन्या उपस्थितिः, अनयोः पदयोः आकाङ्क्षा, ग्रामपद अम्पदयोर्मध्ये विद्यमाना आकाङ्क्षा, एवं योग्यता सन्निधिः। अयं यः कारणसमुदायः वर्तते एवमेव प्रत्येकत्र निरूपणीयं भवति। नाम अम्पद धातुपदयोर्मध्येपि विद्यमाना योग्यता सन्निधिः, अयमेव कारणसमुदायः तादृशविशिष्टबोधं प्रति कारणं भवति इति निरूपणीयं। परन्तु इदानीं कुत्र क्लेशः? अयं यः कारणसमुदायः, नाम उदाहरणार्थं ग्राम अम्पदयोर्मध्ये एव इदानीं विचार्यते, तत्र ग्रामपदाकाङ्क्षितं यद् अम्पदं, ग्रामपदयोग्यं, ग्रामपदसन्निहितं च यद् अम्पदं तदेव विशिष्टबोधं प्रति कारणमिति वक्तव्यं। परन्तु तस्माद् विशिष्टः बोधः भवितुं नार्हति, किन्तु ग्रामनिष्ठं कर्मत्वम् इति अवान्तरबोधे एव भवितुम् अर्हति। अवान्तरबोधे एव अयं कारणसमुदायः चरितार्थो भवति, न तु ग्रामनिष्ठसंयोगानुकूलक्रियानुकूलकृतिमान् इति विशिष्टबोधजननपर्यन्तम् एतेषां व्यापारो नास्ति इति उच्यते। तर्हि एवमेव सर्वत्र, नाम अम्पद धातुपदस्थलेपि चिन्तयामि। अत एव नैयायिकानां मुख्यपक्षस्तु विषकलितपदार्थोपस्थितिः खण्डबोधम् अद्वारीकृत्य पदजन्यविषकलितपदार्थोपस्थितिः खलेकबोधन्यायेन शाब्दबोधः, अयमेव मुख्यपक्षः इति यदा उच्यते तर्हि इदम् आपादयितुं न शक्यते। न इदानीम् एतैः कथं विचारितमस्ति इत्युक्ते कस्यापि पदस्य एवं कारणसमुदायस्य वा विशिष्टबोधजनकता नैयायिकैः वक्तुं न शक्यते। विशिष्टबोधजनकता तु अस्ति, विशिष्टबोधजनकता एव खण्डबोधश्चेदपि
नाम अवान्तरबोधजनकता वक्तुं शक्यते महावाक्यार्थबोधः यः न तत्तु तदेव विशिष्टबोधः इत्युक्ते मम आशयः स एव महावाक्यार्थबोधस्तु इदानीं कारणसमुदायात् जायते इति नैयायिकैः वक्तुमेव न शक्यते किन्तु अवान्तरबोध एव जायते इति वक्तव्यं मया इदं किमर्थम् उक्तं नाम विशिष्टम् एकं योग्यताज्ञानं प्रकल्प्य तस्मात् शाब्दबोधः भवतु इति किमर्थं स्वीकृतम् इत्युक्ते अन्यथा वह्निना सिञ्चति इति वाक्यमपि प्रमाणं स्यात् यतोहि तत्रापि वह्निना इत्यत्र वह्निपद तृतीयवाचक पदयोः आकाङ्क्षा योग्यता सन्निधिर्वर्तते एवं तृतीयावाचकस्य यः पद करणत्ववाचकपदस्य तृतीयायाः एवं धातुपदेन सह आकाङ्क्षा सर्वापि वर्तते कारणसमुदायः अस्ति इति कृत्वा तदपि वाक्यं प्रमाणं स्यात् अतः तत्परिहाराय विशिष्टं योग्यताज्ञानं तु अवश्यं स्वीकार्यम् अतएव नाम पदनिष्ठम् इति स्वीकृत्य आकाङ्क्षा तु पदनिष्ठा अतएव आरम्भे मया इदम् एवमपि उक्तं नाम ग्रामपदजन्य उपस्थित्यव्यवहित उपस्थितिविषयो उपस्थापकं यदम्पदं तर्हि पदे एवम् आनयतु एवमेव योग्यार्थ उपस्थापकञ्च यदम्पदम् इति स्वीकृत्य अन्ततो गत्वा ग्रामपदाकाङ्क्षितं ग्रामपदयोग्यं ग्रामपदसन्निहितं च यदम्पदं तत् ग्रामनिष्ठं कर्मत्वम् इति बोधे एव चरितार्थं भवति इदानीं वैशेषिकानाम् आशयः कः अयं यः अवान्तरबोधः नाम ग्रामनिष्ठं कर्मत्वम् इति यः बोधः सः अनुमित्यात्मकः इति उच्यते चेत् अभीष्टं सिद्ध्यति नाम शब्दस्य अनुमानत्वं व्यवस्थापितं भवति तद् सा अनुमितिः इति कथं निरूप्यते तत्र अनुमानं वर्तते प्रत्ययार्थः पक्षतया निर्देष्टव्यः नाम संयोगः पक्षः संयोगं पक्षीकृत्य तत्र ग्रामपदार्थः साध्यते नाम आधेयतासम्बन्धेन ग्रामपदार्थः साध्यते तर्हि आधेयतासम्बन्धेन संयोगः ग्रामवत् इति बोधः भवति सः ग्रामवान् आम् संयोगः ग्रामवान् आधेयतासम्बन्धेन पदार्थानां परस्परान्वयस्य अभेदसंसर्गेण इत्यादि न्यायः वर्तते अनुमितिस्तु साधुतावच्छेदसम्बन्धेन साध्यप्रकारकज्ञानं न इदानीं प्रकृत्यर्थप्रत्ययार्थमध्ये विचाल्यते प्रत्ययार्थं पक्षीकृत्यैव सर्वत्र अनुमानं करणीयं न तु तथा न तत्रापि प्रत्ययार्थपक्षकमेव अनुमानं कार्यं यतोहि तत्र अनुशासनम् उपकरोति नाम प्रकृतिप्रत्ययो सहार्थं ब्रूतः तयोः प्रत्ययः प्राधान्येन इति अनुशासनं तत्र उपकरोति अन्यथा किं स्यात् तयोराकाङ्क्षा तु उभयत्रापि समाना इति कृत्वा ग्रामपदार्थं पक्षीकृत्य तत्र प्रत्ययार्थोऽपि साधयितुं शक्येत परन्तु तथा सति बोधे विशेषणभावे व्यत्यासः भवेत् परन्तु तादृशविशेषणभावे बोधे तु व्यत्यासो नास्ति इति कृत्वा प्रत्ययार्थं पक्षीकृत्यैव तत्र प्रकृत्यर्थः साधनीयः भवति इदानीं ग्रामनिष्ठं कर्मत्वम् इति बोधः अनुमित्यात्मकः अथा उत अन्यादृशः तत्र वक्तव्यं हेतु निरूप्यते नैयायिकानां पक्षे तु तत्र पदपदार्थयोः सम्बन्धो वर्तते सम्बन्धिनो तौ अतः एकसम्बन्धिज्ञानम् अपरसम्बन्धिस्मारकं भवति इति कृत्वा पदश्रवणे पदार्थज्ञानं जायते इति ते वदन्ति इदानीं मध्ये अनुमितिश्चेत् तत्र परामर्शो वक्तव्यः व्याप्ति तत्सर्वम् उपवादि तत्र इदानीं संयोगः पक्षः संयोगः आधेयतासम्बन्धेन ग्रामवान् नाम यः ग्रामनिष्ठः संयोगः इति यः अवान्तरबोधः ग्रामम् इति पदाभ्यां तदेव प्राचीनमतानुसारेणैव उच्यते तर्हि इदानीं संयोगः आधेयतासम्बन्धेन ग्रामवान् संयोगं पक्षीकृत्य संयोगोद्देश्यक ग्रामविधेयिका अनुमितिर्भवति हेतुः कः इत्युक्ते अम्पदात् इति हेतुनिर्देशः कृतः अम्पदम् इत्युक्ते केवलम् अम्पदं न तद्व्यभिचरितं भवति अतः कथं वक्तव्यम् इत्युक्ते प्रकृतिवाचकं यत् प्रकृतिपदं तत्पदाकाङ्क्षितं तत्पदसन्निहितं तत्पदयोग्यञ्च यद् अम्पदं तदेव अम्पदं हेतुः प्रतिपाद्यत्वसम्बन्धेन हेतुः तथा च योग्यार्थ उपस्था योग्यता अपि अपेक्षते खलु अर्थयोः
आं योग्यतादिमत् पदम् अत एव मया सर्वं तर्हि किं जातमस्ति नैयायिकानां या प्रक्रिया वर्तते यः कारणसमुदायः सः हेतुतया निर्दिष्टः यः बोधः सः इदानीम् अनुमित्यात्मकः इति चेत् पर्याप्तम् इति यः कारणसमुदायः सः हेतुतया निर्दिष्टः तथा च अनुमानं कथं भवति इत्युक्ते संयोगः आधेयतासम्बन्धेन ग्रामवान् अम्पदात् इत्युक्ते नाम ग्रामपदसन्निहितं ग्रामपदाकाङ्क्षितं ग्रामपदयोग्यं अम्पदं हेतुः प्रतिपाद्यत्वसम्बन्धेन तदेव एतादृशविशिष्ट अम्पदादिति उच्यते बोध्यत्वसम्बन्धेन अम्पदादिति व्याप्तिस्तु सामान्यमुखी व्याप्तिरेव वक्तव्या वर्तते नाम यः अर्थः इत्यनेन प्रत्ययार्थः यत्पद इत्यनेन प्रकृतिवाचकं पदं स्वीकार्यं तथा च यत्पदाकाङ्क्षित यत्पदसन्निहित यत्पदयोग्य प्रत्ययपदवत् प्रतिपाद्यत्वसम्बन्धेन सः तद्विशिष्टः इत्युक्ते प्रकृत्यर्थविशिष्टः इति अर्थः इति सामान्यमुखी व्याप्तिं स्वीकृत्य योजयितुं शक्यते यः बोधः भवति नाम संयोगः आधेयतासम्बन्धेन ग्रामवान् इति बोधः सः अनुमित्यात्मकः इति सिद्ध्यति तथा च यः अवान्तरबोधः कारणसमुदायात् जातः इति नैयायिकैः अङ्गीक्रियते सः अनुमितिरूपः इत्येतत् निरूपयितुं शक्यते इति वैशेषिकानाम् एवं रीत्या शब्दस्य अनुमानत्वं व्यवस्थापितम् इति अस्तु ಆಗ್ತೇವ ಹಾಂ एवं चतुर्वादनं जातं महान् सन्तोषः एवमेवं आपादमूलपर्यन्तं गुरूणाम् आकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः महदिदं प्रमोदस्थानम् अस्माकम् एतद्य अस्यां कलाशालायाम् इयं सभा आयोजिता वर्तते यस्यां मयापि भागः गृहीतः तत्र मया पूर्वं बहुवारम् अत्र आगतमासीत् यदा महान्तः विद्वांसः आसन् तत्र तदानीमपि एतादृशसभाः प्रचालिताः इति स्मरामि इदानीमपि सेयं परम्परा अनुवर्तते इति महानयं सन्तोषः अद्य ये विचाराः तत्र प्रस्ताविताः तत्र यद्यपि विषयः नैव तादृशः कठिनः परन्तु नूतनाः विषयाः सन्ति विचारणीयाः सन्ति तत्र गुरुत्वान्तरम् उत्पद्यते अथापि गुरुत्वं नानुभूयते अधिकं गुरुत्वं नानुभूयते इति कथं वा नैयायिकैः उपपादयितुं शक्यते अयम् अत्यन्तं विचारणीयः अंशः इदानीं तत्र शब्दप्रमाणम् अन्यन्नास्ति अनुमानप्रमाणे अन्तर्भवति इति अयं विचारः एवं निरूपयितुं शक्यते परन्तु अनुभवः कस्य वर्तते इति तु विचारणीयम्
अधीतन्यायशास्त्रेणैव शाब्दबोधः अनियादीत्य शाब्दबोधे इति न वक्तव्यं खलु अनुमितिः सम्पादयितुं शक्यते पामराणां जनानां तु शाब्दबोधे एव न स्यात् एवं कृष्णमूर्तिशास्त्रिणः अत्र प्रांशुपालाः आसन् तैः सह अनेकासु सभासु मया विचारः कृतः पूर्वमपि मणिशास्त्रिणः इदानीं निवृत्तानामपि पुनः अत्र स्वीकारः वर्तते एवं तेषां वैदुष्यं तादृशं वर्तते यत् छात्राणाम् इदम् अहोभाग्यं तेषां लाभः अत्र अस्ति इति एवम् अन्येपि तत्र वयसा न्यूनाः सन्ति परन्तु वैदुष्ये तत्र सम्मान्याः वर्तन्ते अधिकं व्युत्पन्नाः मया अनुभूताः नाधिकं वक्तुं शक्नोमि सर्वेषामपि भगवतः गुरूणां च अनुग्रहः विशेषतः स्यादित्युक्त्वा विरमामि अस्माकं शालाम् आगत्य इमं देशं पवित्रीकृत्य छात्रान् स्ववचोभिरनुगृह्य कञ्चित् कालम् अस्माभिः सह यापयितुम् अनुग्रहं कृतवतां श्रीचरणानां कृते भूयो भूयः प्रणामान् समर्पयामः। इदानीम् एतावता कार्यक्रमस्य उपसंहारः कर्तव्यः अस्ति। शान्तिपाठेन उपसंहारः क्रियते। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै।